उमामहेश्वरः अस्ति वा? हरि ओम्। आरम्भः क्रियते। हरि ओम्। श्रूयते? श्रीगुरुभ्यो नमः। कृष्णं वन्दे मन्थपाशधरं दिव्यार्भकाकृतिं शिखाबन्धत्रयोपेतं भैष्मीमध्वकरार्चितम्। श्रीगुरुभ्यो नमः। संस्कृतानुरागिणां समेषाम् अत्यन्तं परिचिता, संस्कृतस्य प्रचाराय प्रसाराय च बद्धदीक्षा, भारते इव विदेशेष्वपि स्वीयं कार्यं कुर्वन्ति इयम् अस्माकं संस्कृतभारती समग्रे जगति अधुना शोभतेतराम् इति कथयितुम् उत्सहते न स्वान्तम्। अस्यैव संस्थायाः अंगभूता विद्वत् परिषद इति अभिधया सुविदिता संस्था शास्त्र संरक्षणाय अहर्निशं प्रयतमाना वर्तते। वर्षत्रयात् पूर्वम् 18अधिक-द्विसहस्रतमे वर्षे इयं विद्वत् परिषत् जनिमवाप। ततः परं सौकर्याय प्रान्तभेदेन विभक्ता च इयम् अभवत्। तत्र अन्यतमा कर्नाटक दक्षिण प्रांतीया इयं विद्वत् परिषत् सेयं गत द्वितीय दिनांकात् आरभ्य ह्यस्तन दिनपर्यन्तं 10 दिनात्मकं शाब्दबोधवर्गं समयोजयत्। यत्र च तत्र भवन्तः आचार्याः कर्नाटक संस्कृत विश्वविद्यालयस्य कुलपतयः के.ई. देवनाथन् महाभागाः प्रशिक्षकाः अभूवन्। शताधिकाश्च छात्राः देशस्यास्य विविध राज्येषु वर्तमानाः भागम् अग्रहीषु। सुसम्पन्नस्य च तस्य शब्दबोधवर्गस्य समारोपसमारोहः इदानीम् आरप्स्यते। अत्र च शास्त्री क्षन्तव्यं, शास्त्री महाभागाः आगताः, तेषां कृते प्रणामान् निवेदयामि। शास्त्रीचरणः आगतः, प्रणामान् निवेदयामि। अस्तु, भवान्। अस्मिन् समारोपसमारोहे अर्घभाजः महामहोपाध्यायाः श्रीमन्तः विश्वनाथ गोपालकृष्ण शास्त्रिणः, विद्वद्वराः के.ई. देवनाथन् महाभागाः, विदुषाम् अग्रेसराः टी.एन्. प्रभाकरवर्याः, विद्वान् वासुदेवन् महाभागः, विद्वान् क.ई. गोपालदेशिकन् महोदयः इत्येते महान्तः प्राधान्यं वहन्ति इति विज्ञापयितुम् इच्छामि। तत्रादौ समारोहस्य अस्य यशसे मङ्गलमाचरति सारस्वतः विनयकिरणः। अयञ्च गुजरात राज्यस्य जट्पुर नगरे केन्द्रीय विद्यालये संस्कृत शिक्षकः सन् गीर्वाणवाण्याः सेवायां रतो विद्यते। तं विनयकिरण महाभागं स्वस्ति वाचनाय आह्वयामि। विनयकिरणः। सर्वेभ्यः नमस्कारः। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। माणिक्यवीणामुपलालयन्तीं मदालसां मञ्जुलवाग्विलासा
माणिक्यवीणामुपलालयन्ती मदालसां मञ्जुलवाग्विलासा माहेन्द्रनीलद्युति कोमलांगी माहेन्द्रनीलद्युति कोमलांगी मातंगकन्या मनसा स्मरामि ये मनसा स्मरामि। चतुर्भुजे चंद्रकलावतंसे कुचोन्नते कुंकुमरागशोणे चतुर्भुजे चंद्रकलावतंसे कुचोन्नते कुंकुमरागशोणे पुण्ड्रेक्षुपाशाङ्कुश पुष्पबाणहस्ते नमस्ते जगदेकमातः माता मरकतश्यामा मातंगी मधुशालिनी माता मरकतश्यामा मातंगी मधुशालिनी कुर्यात् कटाक्षं कल्याणी कदम्बवनवासिनी माता मरकतश्यामा मातंगी मधुशालिनी कुर्यात् कटाक्षं कल्याणी कदम्बवनवासिनी जय मातंगतनये जय नीलोत्पलद्युते जय संगीतरसिके जय लीलाशुकप्रिये स्वस्ति। धन्यवाद। मांगलिकाय श्रीमते विनय किरण महाभागाय कृतज्ञतां निवेदयामि। इतः परं स्वागतव्याहरणम्। अत्र स्वागतिको भवति श्रीमान् नवीनभट्टः गंगोत्री। योऽयं महोदयः जन्मना कर्नाटकस्थ यल्लापुरदेशीयः। शृङ्गगिरौ राजीवगान्धी परिसरे कृतव्याकरणशास्त्राध्ययनः। अधुना च कोयमत्तूरु नगरस्थे अमृत विश्वविद्यालये सहायकाचार्यपदमारूढो वर्तते। स च नवीनभट्टः स्वागतव्याहरणाय आहूयते अधुना। नवीनभट्ट महोदय। किरन्ती मंगलस्मेरैः कटाक्षैः करुणामृतं समये सन्निधत्तान्मे सूक्तिधेनुः सरस्वती। नमो गुरुभ्यः नमः सदसे। दशभ्यो दिनेभ्यः वयं सर्वेपि भारतीय तत्त्वशास्त्राङ्गभूतस्य शाब्दबोधविचारस्य पाठश्रवणे निरताः आस्म। यत्र च आचार्याः प्रोफेसर् काई देवनाथन् आचार्याः अस्मान् सर्वान् अपि पाठितवन्तः। अत्र च सहायभूता संस्कृतभारती विद्वत्परिषद्। अस्याः साहाय्येन अस्मिन्नपि काले नाम
यस्मिन् काले वयम् एकस्मात् प्रदेशात् प्रदेशान्तरं गन्तुमेव नार्हामः तस्मिन्नपि काले यथा पूर्वस्मिन् काले अस्माभिः शास्त्राध्ययनं कृतं तस्यामेव दिशि शास्त्राध्ययनं कर्तुम् अवकाशः प्राकल्पि। अत्र तन्त्रज्ञानमपि अस्माकं साक्ष्यमाचरत्। इदं माध्यमं विना प्रायः इदं कर्म साफल्यं नागमिष्यति। शास्त्राध्ययनं तावत् सर्वत्र शास्त्रेच्छुकैः करणीयमेव, परन्तु तत्र कालः कीदृशः भवति इति प्रश्नः। अतः तादृशाः सर्वाः अपि समस्याः दूरीकृताः अस्माभिः 10 दिनानि यावत् शास्त्राध्ययनं, शास्त्रश्रवणं, चर्चा च कृतं वर्तते। अस्मिन् शाब्दबोधवर्गे यथा मया पूर्वमुल्लिखितम्, अस्माकम् आचार्याः आसन् कर्नाटकसंस्कृतविश्वविद्यालयस्य अधुनातनकुलपतयः, नैकेषु शास्त्रेषु कृतश्रमाः आचार्याः प्रोफेसर् कायि देवनाथन् महाभागाः। इमे च आचार्याः पूर्वोत्तरमीमांसयोः, सांख्यशास्त्रे, व्याकरणे, तर्कशास्त्रे च कृतभूरिपरिश्रमाः सन्ति। ये च बालानां कृते अपि शाब्दबोधं यथा अवगच्छेत् बालः अपि तद्रीत्या पाठितवन्तः। तत् प्रायः वक्ष्यति तेषां वैदुष्यमपि। यतः शास्त्रं यथा कष्टतरं स्यात् तथा बोधनं प्रायः सुलभतरं, परन्तु शास्त्रं सरलतया यथा भासेत तथा पाठनं कष्टाय। तदपि साधितवन्तः अस्माकम् आचार्याः। तेषां तु शास्त्रजगति महती वर्तते गतिः, प्रसिद्धिश्च। 35 वर्षेभ्यः ते पाठयन्तः सन्ति शास्त्रं विविधासु संस्थासु, विविधेषु विश्वविद्यालयेषु च। अस्माकं सुदैववशात् ते अस्मिन् प्रवर्गे अस्माकम् आचार्याः आसन्। तेषां मुखात् वयं सर्वेपि 10 दिनानि शास्त्रं श्रुतवन्तः। तेभ्यः हार्दं स्वागतम् अहं व्याहरामि। धन्यवादः। अद्य च अस्माकं प्रार्थनामुदीकृत्य महामहोपाध्यायाः श्री श्री विश्वनाथ गोपाल कृष्ण शास्त्रिणः राजमहेन्द्रवरंतः अत्र अस्माभिः सह वर्तन्ते। ते च ज्ञानबद्धाः, नैकेषु शास्त्रेषु कृतश्रमाः। तेषां शास्त्रजगति गतिं वक्तुं प्रायः समयः न अलम्। व्याकरणे, न्याये एवञ्च वेदान्तशास्त्रे आचार्याणां गतिर्वर्तते, मीमांसायां च। इमे अस्माकं कृते लब्धाः इत्येव महत् सन्तोषस्थानम्। यतः राजमहेन्द्रवरंतः इमे सन्ति, अपि च एतेषाम् आचार्याणां समयः अस्मभ्यं लब्धः इति महदस्माकं भागधेयम्। आचार्याणां कानिचन साधनानि अहम् अत्र उपस्थापयितुं प्रयतिष्ये। महामहोपाध्यायः इति बिरुदः अस्ति। शास्त्ररत्नाकर इत्यपि एतेषां बिरुदावलिषु वर्तते। शास्त्रनिधिरिति, एवञ्च शास्त्रविद्वन्मणि इति, एवञ्च प्रेसिडेंट अवार्ड, राष्ट्रपति पुरस्कारः इति यद्वदामः तदपि आचार्यैः लब्धं वर्तते। तेभ्यः आचार्येभ्यः सप्रणति सश्रद्धं हार्दं धन्यवादान् अहं निवेदयामि। एवञ्च कार्यक्रमेऽस्मिन्
कश्चन विशिष्टः कार्यक्रमोऽपि भवतु येन अत्र भागग्राहिणः एवञ्च शास्त्रजगति इदानीं ये प्रविष्टवन्तः तेभ्यः काचित् दिक् प्रदर्शनं भवतु इति धिया वाक्यार्थोऽपि निश्चितः वर्तते। यत्र च विचारः वर्तते धात्वर्थः इति। आदशदिनम् अस्माभिः यः शास्त्रार्थविचारः कृतः तस्मिन्नेव विचारे अद्यापि शास्त्रगोष्ठी प्रवर्तते अग्रिमे काले। तत्र च PR वासुदेवन नंबूदरी महाभागाः इमे चेन्नई मैलापुर संस्कृत कलाशालायां शास्त्राध्यापकाः वर्तन्ते न्यायशास्त्रे। ते अस्मत् कार्यक्रमे अद्य उपस्थिताः सन्ति। तेभ्यः हार्दं स्वागतं कामये। एवञ्च तस्यां गोष्ठ्याम् अस्माकं पुरस्ताद् भविष्यन्ति कायी गोपालदेशिकन् महाभागाः। इमे च एर्नाकुलं प्रदेशस्थे चिन्मय विश्वविद्यापीठे न्यायशास्त्र प्राध्यापकाः सन्ति। तेभ्योऽपि हार्दं स्वागतं व्याहरामि। कार्यक्रमोऽयं संस्कृतभारत्या आयोजितः। अद्य संस्कृतभारती कर्णाटक दक्षिणप्रान्तस्य अध्यक्षाः एवञ्च ते विद्वत्परिषदः अपि संस्कृतभारत्याः या अंगभूता संस्था विद्वत्परिषद् तस्याः अपि अध्यक्षाः सन्ति श्रीमन्तः TN प्रभाकर महोदयाः। तानहं सश्रद्धं सप्रणति स्वागतं व्याहरामि। एवञ्च अखिलभारतीय अधिकारिणः सन्ति संस्कृतभारत्याः एवञ्च प्रान्त अधिकारिणः सन्ति। तेभ्यः समेभ्योऽपि स्वागतं वितनोमि। अस्माकं कार्यक्रमस्य प्राणभूताः जीवभूताः श्रोतारः एवञ्च शास्त्रेषु व्याकरणे न्याये वा मीमांसायां वा कृतश्रमाः नैके विद्वांसः सन्ति। केवलम् अत्र न छात्राः सन्ति परञ्च विद्वांसः सन्ति, मद्गुरुतुल्याः गुरवः गुरुस्थानीयाः सन्ति। तेभ्यः समेभ्योऽपि एकेनैव वाक्येन सप्रणति सश्रद्धं स्वागतं व्याहरामि। एवञ्च मन्मित्राणि सन्ति। तेभ्यः समेभ्योऽपि स्वागतं व्याहृत्य स्वागतिकाय एवञ्च कार्यक्रम निरूपकाय एवञ्च आयोजकाय अपि मत्पक्षतः स्वागतं व्याहृत्य स्वागतकर्मणः विरमामि। धन्यवादाः। नमो नमः। स्वागतिकाय नवीन भट्ट महाभागाय धन्यतावादाः समर्प्यन्ते। इतः परं विशिष्टः कश्चन कार्यक्रमः प्रवर्तते यश्च वाक्यार्थनाम्ना शास्त्रप्रपञ्चे प्रसिद्धो वर्तते। वादे वादे जायते तत्त्वबोधः इत्युक्तिः समेषां श्रुतिपथं गत एव वर्तते। तत्त्वबोधहेतुः स च शास्त्रीयवादः एव वाक्यार्थपदेनोच्यते। तात्पर्थः इत्यस्मिन् विषये वाक्यार्थः प्रवर्तते अधुना। तत्र वादिप्रतिवादिनो भवतः विद्वान् वासुदेवन महाभागः, विद्वान् क.इ. गोपालदेशिकन् महोदयश्च। अयि भोः विद्वांसौ, भवतोः वाक्यार्थं श्रोतुम् उत्सुकाः वर्तामहे वयम्। तदत्र आत्मानं दर्शयन्तो वाक्यार्थे प्रवृत्तौ भवताम् इति निवेदया। नमस्सभायै सभाध्यक्षान् प्रणम्य अस्मदाचार्यान् अभिवन्द्य समुपस्थितान् प्रणम्य च अत्र धात्वर्थविचारः इति विषयम् अधिकृत्य वाक्यार्थः क्रियते। आवाभ्याम् अयं धात्वर्थविचारः व्युत्पत्तिवादग्रन्थे द्वितीया विभक्ति प्रकरणे भट्टाचार्यैः
कृतो वर्तते तं विचारं तद्ग्रन्थरीत्या अत्र आवाभ्याम् उपस्थाप्यते। तत्र आदौ कर्मणि द्वितीया इति द्वितीयायाः प्रकरणम् आरब्धं भट्टाचार्यैः। तत्प्रसङ्गेन तत्र धात्वर्थः कः इति कश्चन विचारः प्रस्तुतः अस्ति। अतः तद्रीत्यैव अत्र विचारः प्रस्तूयते। तत्र सूत्रमस्ति, द्वितीयाविधायकं सूत्रं कर्मणि द्वितीया इति। तर्हि सूत्रस्य अर्थः कः इत्युक्ते कर्मणि इति सप्तम्याः वाचकत्वम् अर्थः। अत्र कर्मपदं भावप्रधानतया कर्मत्वपरं भवति। तर्हि वाचकत्वं सप्तम्यर्थः। तत्र सप्तम्यर्थे वाचकत्वे कर्मपदबोध्य कर्मत्वस्य निरूपितत्वसम्बन्धेन अन्वयः, वाचकत्वस्य च सप्तम्यर्थस्य आश्रयतासम्बन्धेन द्वितीया इति पदजन्य द्वितीया विभक्तौ अन्वयः। द्वितीया पदार्थः या द्वितीया विभक्तिरस्ति तस्याम् आश्रयतासम्बन्धेन सप्तम्यर्थस्य वाचकत्वस्य अन्वयः। तथा च कर्मत्ववाचिका द्वितीया इति सूत्रार्थः। अत्र कर्मत्वं नाम किम् इत्युक्ते क्रियाजन्यफलशालित्वं कर्मत्वम् इति स्वीक्रियते। तत्र तावत् क्रिया धातुतः एव लभ्यते। एवं जन्यजनकभावः तावत् सम्बन्धमर्यादया भासते, इत्युक्ते आकाङ्क्षाभास्यः इति स्वीक्रियते। तर्हि अवशिष्टं फलमेव द्वितीयया बोध्यते। तथा च ग्रामं गच्छति चैत्रः इत्यत्र शाब्दबोधः इत्थं भवति। ग्रामपदोत्तर द्वितीयायाः फलम् अर्थः प्रकृते फलं तु संयोगः। तर्हि तत्र द्वितीयार्थे संयोगे ग्रामपदार्थस्य ग्रामस्य आधेयतासम्बन्धेन अन्वयः। तर्हि ग्रामनिष्ठसंयोगः इति द्वितीयान्तस्य अर्थः। अनन्तरं तादृशसंयोगस्य जनकतासम्बन्धेन गम धात्वर्थे व्यापारे अन्वयः। तर्हि तादृशव्यापारस्य आख्यातार्थे कृतौ अनुकूलत्वसम्बन्धेन अन्वयः। कृतेश्च आश्रयतासम्बन्धेन प्रथमान्तपदोपस्थाप्ये चैत्रे अन्वयः। तथा च ग्रामनिष्ठ संयोगजनक व्यापारानुकूल कृत्याश्रयः चैत्रः इति ग्रामं गच्छति चैत्रः इति वाक्यात् बोधो भवति। महोदय स्पष्टं नास्ति भाषणं। वदतु एकवारं। श्रूयते किन्तु स्पष्टता नास्ति ध्वनौ। एकं क्षणम्। इदानीं श्रूयते वा? स्पष्टं। भवद्भिः अनन्यलभ्यशब्दार्थः इति न्यायं पुरस्कृत्य
एतावता द्वितीयार्थः फलं धात्वर्थः व्यापारः इति अभिहितं, किन्तु धात्वर्थः फलावच्छिन्नव्यापारः खलु धात्वर्थः, तथा च गमिधात्वर्थः संयोगावच्छिन्नव्यापारः, त्यजिधात्वर्थश्च विभागावच्छिन्नव्यापारः। तत्र धातुना यथा व्यापारः उपस्थापितः तथा संयोगरूपं फलमपि उपस्थापितं, जन्यजनकभावसम्बन्धोऽपि उपस्थापितः इति कृत्वा फलस्य अन्यलभ्यत्वात् कथं तस्य द्वितीयार्थत्वम् इति शङ्का परम् अवशिष्यते। सत्यं, किन्तु अत्र फलावच्छिन्नव्यापारः न धात्वर्थः, किन्तु व्यापारमात्रं धात्वर्थः इति स्वीक्रियते। अत एव फलस्य धातुना अलाभे द्वितीयया तस्य लाभार्थमेव द्वितीयायाः फलम् अर्थः इत्युच्यते। तेन अनन्यलभ्यशब्दार्थः इत्यस्य विरोधो नास्ति। ननु अत्र शङ्का भवति, यदि व्यापारमात्रं धात्वर्थः तर्हि ग्रामं गच्छति ग्रामं त्यजति इत्यादि स्थलेषु अनुभूयमानं प्रतीति वैलक्षण्यं न स्यात्। अयम् अभिप्रायः ग्रामं गच्छति इत्यत्रापि गमिधात्वर्थः व्यापारः, ग्रामं त्यजति इत्यत्रापि त्यजिधात्वर्थः व्यापारः। अस्मिन् स्थलद्वयेपि अस्माभिः प्रतीत्योः वैलक्षण्यम् अस्माभिः अनुभूयते, किन्तु यदि व्यापारमात्रं धात्वर्थः तर्हि उभयत्रापि व्यापारविषयकः बोध एव जायते इति कृत्वा समानाकारकबोधस्य जायमानत्वात् प्रतीयमानं यत् वैलक्षण्यं, बोधयोः प्रतीयमानं यद् वैलक्षण्यं तद् न स्यात् इत्यापत्तिः तदवस्थैव। इमाम् आपत्तिम् एवं वारयति। तत्र गम्यादि पदशक्तिज्ञानजन्य उपस्थितेः शाब्दबोधं प्रति यदा कारणत्वं स्वीक्रियते तत्र केवलं गम्यादिपदजन्य व्यापारविषयकशाब्दबोधः नैव भवति, किन्तु फलप्रकारक व्यापारविशेषक एव शाब्दबोधः भवति इति कृत्वा गम्यादिपदशक्तिज्ञानजन्य अर्थोपस्थितेः तादृश संयोगरूप फलविशेष प्रकारक व्यापार विशेषक शाब्दबोधं प्रति कारणत्वं स्वीक्रियते। इत्युक्ते तत्तत् फलविशेष प्रकारक व्यापार विशेषक शाब्दबोधं प्रति तत्तत् धातु विशेष जन्य व्यापारोपस्थितिः कारणम् इति कार्यकारणभावः स्वीक्रियते। तर्हि ग्रामं गच्छति इत्यत्र संयोगावच्छिन्न व्यापार बोधः अपेक्षितश्चेत् तर्हि गम्यादिपदजन्य व्यापारोपस्थितिः तत्र कारणं, न तु त्यागादिपदजन्य त्यजिधातुजन्य व्यापारोपस्थितिः तत्र कारणं न भवति। तर्हि विशेषकार्यकारणभावस्वीकारेण तथा बोधयोः वैलक्षण्यं स्वीकर्तुं शक्यते, वैलक्षण्यम् उपपादयितुं शक्यते। तथा च संयोगावच्छिन्न व्यापार विषयक शाब्दबोधं प्रति गम्यादिपदशक्तिज्ञानजन्य व्यापारोपस्थितिः कारणं, विभागावच्छिन्न व्यापार विषयक शाब्दबोधं प्रति त्यजिधातुजन्य व्यापारोपस्थितिः कारणम् इति कार्यकारणभावः स्वीक्रियते। तर्हि कारणवैलक्षण्येन कार्यवैलक्षण्यमपि सिद्ध्यति इति। अपि च अत्र अन्वयबोध औपयिक आकांक्षा अपि कारणम् इति स्वीक्रियते। तर्हि ययोः पदयोः यादृशान्वयबोधे आकांक्षा तयोरेव अर्थयोः शब्दबोधः भवति, अन्वयबोधः भवति
इति नियमः स्वीक्रियते। तथा च द्वितीयादिना गम्यादिसमभिव्याहारादेव संयोगावच्छिन्न व्यापारविषयकशाब्दबोधो जायते, न तु त्यागादि द्वितीयादिसमभिव्याहृत त्यजिधातुना तादृशशाब्दबोधो न जायते। कुतः? तत्र गम्यादिसमभिव्याहाररूप आकांक्षायाः अभावात् इति। एवं कार्यकारणभावभेदेन तत्र बोधयोः वैलक्षण्यं वक्तुं शक्यते। धातोः व्यापारः एव अर्थः इति सिद्ध्यति। ननु भवद्भिः धातुविशेषजन्य व्यापारोपस्थितेः कारणत्वम् अङ्गीकृत्य एकं कार्यकारणभावं प्रकल्प्य ग्रामं गच्छति ग्रामं त्यजति इति स्थलद्वयेपि अनुभूयमानं यत् प्रतीतिवैलक्षण्यं तदुपपादितम् आस्तां नाम यद्यपि कर्मप्रत्ययान्तसमभिव्याहृतस्थले अयं नियमः सङ्गच्छते, तथापि अहम् एकं स्थलान्तरं प्रदर्शयिष्यामि यत्र कर्मप्रत्ययान्तसमभिव्याहारो नास्ति, अर्थात् गच्छति त्यजति इति, अथवा त्यागो त्यागः गमनम् इति। तत्र तु कर्मप्रत्ययान्तसमभिव्याहारो नास्ति इति कृत्वा भवद्भिः पूर्वोक्तः कार्यकारणभावः अत्र न प्रसारयितुं शक्यते। तथा च गच्छति इत्यत्रापि गमिधातुना व्यापारसामान्यम् उपस्थाप्यते, त्यजति इत्यत्रापि त्यजिधातुना व्यापारसामान्यम् उपस्थाप्यते इति कृत्वा व्यापारविषयकशाब्दबोधः उभयत्र समानरीत्या जायते इति कृत्वा अत्रापि प्रतीयमानम् अनुभवयोः वैलक्षण्यं यत् प्रतीयमानम् अनुभवसिद्धं तद् बाध्येत। अत्र च प्रतीत्योः वैलक्षण्यं तु अनुभवसिद्धमेव, तद् अस्माभिः अपन्नोतुं न शक्यते। यदि च किञ्च यदि तदपि भवद्भिः नाङ्गीक्रियते तर्हि व्युत्पन्नानामपि त्यागादितात्पर्येणापि गमनादिपदप्रयोगः स्यात् इत्यापत्तिः अत्र भवत्येव भवतां पक्षे। सत्यं, यद्यपि व्यापारविषयकबोधः उभयत्र समानः भवति, तथापि लक्षणया गम् धातोः तावत् संयोगावच्छिन्नव्यापारः इति अर्थः स्वीक्रियते। एवं लक्षणया त्यजिधातोः त्यागावच्छिन्नव्यापारः स्वीक्रियते। तर्हि लक्षणाभेदात् बोधे अपि वैलक्षण्यं सम्पादयितुं शक्यते। अत्र कः क्लेशः अस्ति? नन्नु एवं लक्षणया बोधयोः वैलक्षण्यम् उपपादयितुं शक्यते अस्तु, तथापि शक्त्या विलक्षणबोधः न जायते। यतः शक्तिप्रयोज्यः यः बोधः सः उभयत्रापि व्यापारसामान्यविषयकः इति कृत्वा लक्षणया विलक्षणबोधजननेपि शक्त्या विलक्षणबोधो न जन्यते इत्यापत्तिः तदवस्थैव अस्ति खलु। वस्तुतस्तु तत्र गम्यादिपदशक्तिज्ञानात् कदाचिदपि फल अविषयकबोधः नैव अनुभूयते। तर्हि गम्यादिपदशक्तिज्ञानात् फल अविषयकबोधस्य कुत्रापि अजननात् तत्र आपादक अभावेन आपत्तिः कर्तुमेव न शक्यते। कुतः नास्ति इत्युच्यते इति चेत् तत्र गम्यादिपदशक्तिज्ञानजन्य अर्थोपस्थिति यदा भवति तदानीं तादृश उपस्थितिघटिता या सामग्री तस्यां सामग्र्यां फलविशेषविषयकबोधसामग्र्याः अपि प्रवेशः कर्तव्यः। यतोहि गम्यादिपदशक्तिज्ञानात् कदापि फल अविषयकबोधः अनुभवसिद्धो नास्ति। इदमेव अत्र एतादृशसामग्र्याः सामग्री नियतत्वं द्योतयति। कीदृशसामग्री नियतत्वम् इत्युक्ते फलविशेषविषयकबोधसामग्री नियतत्वं शक्तिज्ञानजन्य उपस्थितिघटितसामग्र्याः सम्भवति। तेन तत्र फलविशेषबोधकसामग्री
तावत् द्वितीयादिसमभिव्याहारः एवं तज्जन्य उपस्थिति घटिता सामग्री सा सामग्री प्रकृते नास्ति इति कृत्वा गम्यादिना केवल व्यापार विषयक बोध एव न प्रसिद्धः इति आपादकाभावेन आपत्तिः कर्तुमेव न शक्यते किल। ननु भवद्भिः गम्यादिशक्तिज्ञानजन्य पदार्थोपस्थिति घटित सामग्र्यां फल विशेष बोधक सामग्र्याः प्रवेशः कृतः। सामग्र्याः प्रवेशं कृत्वा च भवद्भिः उक्तस्य दोषस्य परिहारः कृतः, किन्तु तथा निवेशः कर्तुं शक्यते वा इत्येकवारं परिशीलनीयम्। अत्र त्यजि गम्योः, त्यजि धातुः गम्यि धातुः अस्ति, तयोः धात्वोः कश्चित् पुरुषः यदा एकार्थत्वं मनुते, अर्थात् तयोः मिथ पर्यायतां कश्चित् मनुते, तर्हि तस्य पुरुषस्य उभयत्रापि जायमानः बोधः समानाकारकः इति वक्तव्यम्। यदि समानाकारकः बोधः न जायते तर्हि पर्यायत्वमेव भज्येत। तर्हि समानाकारक बोध निर्वाहार्थं जायमाने बोधे फल अविषयकत्वं वाच्यं। यतः यदि फलं तत्र विषयः स्यात् तर्हि समानाकारकत्वमेव भज्येत खलु। अतः फलस्य तत्र विषयत्वं नास्ति इति वक्तव्यं। तथा च भवद्भिः उक्तः नियमः भज्यते इति। कथम् इत्युक्ते गम्यादिशक्तिज्ञानजन्य पदार्थोपस्थित्या फल अविषयक शाब्दबोधस्य कुत्राप्यजननात् इति भवद्भिरुक्तं। तथा नास्ति। स्थल विशेषे एतादृश स्थले गम्यादिशक्तिज्ञानजन्य पदार्थोपस्थित्या फल अविषयकोऽपि शाब्दबोधः भवितुमर्हति इत्यनेन निर्णेतुं शक्यते। यदि च एवं निर्णीयते तर्हि गम्यादिशक्तिज्ञानजन्य पदार्थोपस्थिति घटित सामग्र्यां फल विशेष विषयक बोधजनक सामग्र्याः निवेशः भवद्भिः कर्तुं न शक्यते। यदि च सामग्र्याः निवेशः भवद्भिः न क्रियते तर्हि भ्रान्तस्य पुरुषस्य यथा समानाकारकः बोधः जायते तथा अभ्रान्तस्यापि पुरुषस्य समानाकारक बोधः जायते एव। तथा च यदि समानाकारकः बोधः जायते तर्हि तच्च भवद्भिः यदि अङ्गीक्रियते तर्हि व्युत्पन्नानामपि पुरुषाणां त्यागादितात्पर्येण गमनादिपदप्रयोगः स्यात् इति यत् मया उद्भावितं दूषणं तदवस्थमेव भवति इत्याशङ्का अस्ति एव। तत्र इत्थं समाधीयते, तत्र कर्म प्रत्यय असमभिव्याहृत गम्यादेः तत्तत् फलावच्छिन्न व्यापारे एव अनादि तात्पर्यं कल्प्यते। एवं यत्र गम्यादि समभिव्याहृत कर्म प्रत्ययः वर्तते तत्रापि कर्म प्रत्ययस्य तत्तत् फल विशेषे एव अनादि तात्पर्यं कल्प्यते। तर्हि अनादि तात्पर्यवशादेव तत्र गम्यादीनां तत्तत् फलावच्छिन्न व्यापार तात्पर्येण स्वारसिक प्रयोगो भवति। एवं च ग्रामं गच्छति इत्यत्र द्वितीयादिनापि संयोगादिरूप फल विशेष तात्पर्येणैव गम्यादि पदानां स्वरसतः प्रयोगः भवति। तर्हि अनादि तात्पर्यम् अत्र स्वारसिक प्रयोग नियामकं भवति इति स्वीक्रियते। तेन इदानीं पूर्वोक्त अविलक्षणबोधः नैव आपादयितुं शक्यते, यतोहि गम्यादीनां संयोगावच्छिन्न व्यापारे एव तात्पर्यमस्ति, न तु केवल व्यापारे। तेन एकार्थ तात्पर्येण प्रामाणिकानां तावत् गमनत्यागादिपदप्रयोगः स्वारसिकः न भवति। ननु भवद्भिः स्वारसिकप्रयोगः इत्युक्तम्। इदं च भवद्भिः निरूपणीयम् इदानीं प्रयोगे स्वारसिकत्वं नाम किम् इति। प्रयोगे स्वारसिकत्वं नाम शक्तिभ्रम अनधीन प्रयोजन प्रतिसन्धानाजन्यः यः प्रयोगः सः स्वारसिकप्रयोगः इत्युच्यते। तत्र शक्तिभ्रम अनधीनत्वं
इति प्रयोगे अस्ति। यथा यत्र तावत् गङ्गायां घोषः इति शक्तिभ्रमात् तादृशप्रयोगः भवति। तादृशप्रयोगस्य स्वारसिकत्ववारणार्थं शक्तिभ्रम अनधीनत्वम् इति। प्रयोजनप्रतिसन्धान अजन्यत्वं यत्र तावत् शैत्यपावनत्वादिरूपप्रयोजनमुद्दिश्य गङ्गायां घोषः इति प्रयोगः क्रियते, तत्र आधुनिकैः लक्षणा स्वीक्रियते इति कृत्वा तादृशप्रयोगस्य स्वारसिकत्वं नास्ति। अतः तद्वारणाय प्रयोजनप्रतिसन्धान अजन्यत्वं प्रयोगे विशेषणं। तेन शक्तिभ्रम अनधीन लक्षणाज्ञानं विना यः प्रयोगः क्रियते सः प्रयोगः स्वारसिकप्रयोगः। प्रकृते अपि शक्तिभ्रमोऽपि नास्ति, लक्षणाज्ञानमपि नास्ति। अतः अनादितात्पर्येण स्वारसिकप्रयोगः उपपादयितुं शक्यते। ननु भवद्भिः अनादितात्पर्यमेव स्वारसिकप्रयोगनियामकम् इति भवतां मतं प्रतिभाति, किन्तु तत् कथं? तदर्थबोधकत्वमेव स्वारसिकप्रयोगनियामकम् अस्तु, किमर्थम् अनादितात्पर्यमेव स्वारसिकप्रयोगनियामकम् इति अनुधावनीयम्? सत्यं, तदर्थबोधकत्वं तदर्थतात्पर्येण स्वारसिकप्रयोगनियामकम् इति सामान्यतः वक्तुं न शक्यते। यतोहि घटादिपदात् शक्तिभ्रमेण पटस्यापि बोधः भवति। तर्हि पटरूप अर्थबोधकत्वं घटपदस्य अस्ति इति कृत्वा पटादितात्पर्येणापि घटादिपदस्य स्वारसिकप्रयोगः स्यात्। अतः तदर्थबोधकत्वम् इति तु न तादृशस्वारसिकप्रयोगे नियामकम् इति वक्तुम्। अस्तु, तदर्थबोधकत्वं न स्वारसिकप्रयोगनियामकं, किन्तु शक्त्या बोधकत्वं स्वारसिकप्रयोगनियामकम् आस्ताम्। तदपि वक्तुं न शक्यते। यतोहि निरूढलक्षणया अपि यत्र अर्थबोधः भवति तत्रापि स्वारसिकप्रयोगः स्वीक्रियते। यथा रथो गच्छति, घटः नश्यति इत्यादि स्थले आख्यातार्थः निरूढलक्षणया आश्रयत्वं भवति। तर्हि आश्रयत्वरूप अर्थतात्पर्येण आख्यातस्य प्रयोगः स्वारसिकप्रयोगः निरूढलक्षणया क्रियते एव इति कृत्वा तत्र शक्त्या अर्थबोधकत्वं नास्ति इति कृत्वा रथो गच्छति इति अथवा घटः नश्यति इति स्वारसिकप्रयोगो न स्यात्। अस्तु, एतावता भवद्भिः इदम् उक्तं स्यात्, शक्तिभ्रमं लक्षणाज्ञानं च विना गमि समभिव्याहृता द्वितीया विभागं न बोधयति इति भवतां मतम् इदानीं प्रतिभाति। किन्तु इदमपि कथं स्यात्? यतः तात्पर्यभ्रमः सम्भाव्यते कुत्रचित् स्थलेषु, तेन तात्पर्यभ्रमेण शक्तिप्रमायां सत्यामपि विभागावच्छिन्नव्यापारं गमिः बोधयितुं शक्नोति। तथा च शक्तिभ्रमं लक्षणाज्ञानं च विना गमिसमभिव्याहृता द्वितीया विभागं न बोधयति इति भवताम् अभिप्रायः न युक्तः प्रतिभाति। वस्तुतः तत्र अयं न अभिप्रायः, भवदुक्तः यः अभिप्रायः सः न सम्मतः। वस्तुतः तत्र तु लक्षणाज्ञानं विना भ्रम अनधीन तादृश बोधः नैव भवति इत्येव तत्र नियमस्य तात्पर्यम्। तर्हि अत्र तावत् यद्यपि शक्तिप्रमा अस्ति, लक्षणाज्ञानं च नास्ति, तथापि तात्पर्यभ्रमः भवति इति कृत्वा गम्यादेः तावत् विभागादिरूप अनादितात्पर्यभ्रमः अत्र अस्ति इति कृत्वा तादृशतात्पर्यभ्रमेण शक्तिप्रमा अस्ति चेदपि तादृशबोधः भवति। तर्हि नियमस्य अयम् अभिप्रायः लक्षणाज्ञानं विना भ्रम अनधीन तादृशबोधः नैव भवति इत्येव। तर्हि अत्र तु तात्पर्यभ्रमेणैव तादृशबोधः उपपादयितुं शक्यते इति कृत्वा अत्र स्वारसिकप्रयोगवारणं कर्तुं शक्यते।
किञ्च अत्र भ्रमः इत्यनेन भ्रमत्वसामान्यनिवेशात् तत्र तात्पर्यभ्रमः द्विविधः भवितुम् अर्हति। वक्तुः कदाचित् तात्पर्यभ्रमः भवति, श्रोतुः अपि कदाचित् तात्पर्यभ्रमः भवति। तेन भ्रमत्वसामान्येन अत्र भ्रमस्य स्वीकारात् यत्र तावत् वक्तुः गम्यादिना गम्यादेः विभागावच्छिन्नव्यापारे अनादितात्पर्यभ्रमः अस्ति, श्रोतुः तात्पर्यभ्रमः नास्ति, तस्य तु तेन वक्तृतात्पर्यम् अवगतमस्ति, तस्य तावत् ग्रामं गच्छति इति वाक्यात् त्यागादिविषयकशाब्दबोधः अनुभवसिद्धः भवति। तर्हि तत्र शक्तिज्ञानं लक्षणाज्ञानं विना श्रोतुतात्पर्यभ्रमः नास्ति चेदपि विलक्षणबोधः कथं भवति इत्युक्ते वक्तृतात्पर्यभ्रमात् भवति। अतः वक्तृतात्पर्यभ्रमाधीनः एव सः शाब्दबोधः भवति इति कृत्वा तत्रापि स्वारसिकप्रयोगवारणं कर्तुं शक्यते इति तेन व्यापारमात्रं धात्वर्थः इति प्राचीनमताभिप्रायेण निरूपितो वर्तते। अलम् इति भाति। धन्यवादः। धन्यवादः। नमस्कारः। येन च वाक्यार्थस्वरूपम् अवगतम् अस्माभिः। इयं सभा भवन्तौ साधुवादैः तोषयितुम् इच्छति इति वदन् वाक्यार्थपटवे विदुषे वासुदेवन महाभागाय तादृशाय एव क.ई. गोपालदेशिकन् महोदयाय च धन्यतावादं समर्पयामि। समारोहस्य अस्य अग्रिमो भागः अनुभवकथननामकः। अनुभवं श्रोतुम् इच्छामो वयम्। दशदिनात्मके अस्मिन् शाब्दबोधवर्गे शताधिकाः जिज्ञासवः भागमवाक्षुः। तेषु द्वित्राः नैजम् अनुभवम् आविष्कर्तुम् आहूयन्ते अस्माभिः इदानीं। वर्गेऽस्मिन् गुणा इव दोषाः अपि यदि भवताम् अनुभवपथम् आगताः तर्हि अवश्यम् अत्र ते वक्तव्याः। ते च अग्रिमेषु वर्गेषु निर्दोषता सम्पादना हेतवो भविष्यन्ति इति विवक्षा। तत्रादौ हिमाचल प्रदेशे वर्तमानं किशोरनामानम् आह्वये। अयञ्च शास्त्रप्रपञ्चे प्रवर्तयन् वर्तते। इदानीं किशोरः स्वानुभवं कथयति। प्रणामाः आचार्येभ्यः सर्वेभ्यः विद्वद्भ्यः ज्येष्ठेभ्यः सर्वेभ्यः प्रणामाः। शाब्दबोधवर्गस्य अनुभवः कथनीयः इति उपस्थितः। किञ्च अयमनुभवः अनिर्वचनीयः यथा माधुर्यं तथा। अथापि किञ्चित् वक्तुम् उत्सहे प्रसङ्गे सति। अष्ट-नववर्षेभ्यः पूर्वं यदा राजीव गांधी परिसरे अध्ययनावसरे एतेषाम् आचार्याणां विषये बहु श्रुतम् आसीत्। ततः परं अखिल
भारतीय संस्कृत छात्र प्रातिपदिक समारोहे तिरुपतौ एते दृष्टाः श्रुताश्च। एतेषां वैदुष्यं तु पूर्णमासीत्। अतः तदानीम् एका इच्छा आसीत्, किञ्चित् अपेक्षते। यथा श्रीमद्भागवते उक्तं, भाग्योदयेन बहुजन्मकृतेन सत्संगमं च लभते पुरुषः यदा वै इति श्लोकार्धं। तदेव भाग्य बहुजन्मकृतेन भाग्योदयेन सत्संगमः लभ्यते। सः च इदानीं सा इच्छा इदानीं फलिता अस्मिन् वर्गे। वस्तुतः अयं शाब्दबोधवर्गः अस्मिन् वर्गे शाब्दबोधाख्यः विषयः अतीव गभीरः वर्तते। तत्र शाब्दबोधकारणानि यथा तत्त्वचिन्तामणौ प्रत्येकस्यापि विषयस्य आसक्तिवादः, योग्यतावादः, तात्पर्यवादः, उच्छन्नप्रच्छन्नवादः इत्येवं वादाः सन्ति। तेषां सर्वेषामपि अध्ययनम् एतेषु 10 दिनेषु वा प्रतिदिनम् एकहोरा अध्ययनेन तत् सर्वं स्प्रष्टुं न शक्यते। यद्यपि अथापि एतेषाम् आचार्याणां वैदुष्यं पुनः शैली अतीव सरलया गिरा च एतैः तत्सर्वम् अपि सर्वोऽपि विषयः स्पृष्टः सम्यक् बोधितश्च इति आत्मानम् अहं धन्यं मन्ये। एवमेव नादिकं वच्मि, अयमेव अनिर्वाच्यः कश्चन अनुभवः माधुर्यस्वरूपः सर्वैरपि अनुभूतः स्यात् इति भावयामि। पुनः इदम् ऑनलाइन माध्यमेन यथा अयं वर्गः प्रवृत्तः, भविष्ये कदाचित् तस्याः इच्छायाः फलं पक्वं भविष्यति, यदा इदम् ऑफलाइन अपि भवेत् इति संभाव्य विस्तरात् विरमामि। प्रणामः, धन्यवादः। किशोर महोदयाय धन्यतावादं समर्पयामि। इतः परं नैजम् अनुभवं शब्दैः आविष्करोति सुहृद्वरः विद्वान् महेश काकत्कर महाभागः। अयञ्च कर्नाटके कोप्प नामके प्रदेशे पदवीपूर्व विद्यालये संस्कृताध्यापकः वर्तते। यस्य च शास्त्रे इव कलास्ति गतिरस्ति। इदानीं कलावान् महेशः काकत्करः भाषते। महेश काकत्कर। हरि ओम्। श्री शारदा, मम वचनं श्रूयते वा? श्रूयते। श्री शारदा गुरुभ्यो नमः। नमस्कारः। सर्वादौ एतस्य शाब्दबोधवर्गस्य आध्वर्यवस्थानं स्वीकृत्य अस्मान् बोधितवान् आचार्यः के ई देवनाथन् महोदयः, तस्य कृते हार्दाः धन्यवादाः, प्रणामाश्च। कर्नाटक संस्कृत विश्वविद्यालयः एवं संस्कृत भारती सहयोगेन एषः कार्यक्रमः प्रवृत्तः। कुलपति महोदयः शास्त्राणां संरक्षणे बद्धकटिः अस्ति इति सम्यक् ज्ञातम्। एषः महोदयः कर्नाटक विश्वविद्यालयस्य कुलपतिः अस्ति इति अस्माकं भागधेयम्। वस्तुतः नाहं शास्त्रवेत्ता, इत्युक्ते न्यायव्याकरणमीमांसादिशास्त्रेषु मम परिश्रमः नास्ति। अहं साहित्यशास्त्रमधीतवान्, सामान्यविद्यालये संस्कृतपाठं कुर्वन्नस्मि सामान्यस्तरे। किन्तु मम अध्ययनसमये तर्कसङ्ग्रहपाठनसमये शाब्दबोधः पाठितः यत्र पूर्णप्रज्ञविद्यापीठे। अतः शाब्दबोधे किञ्चित् प्रवेशः आसीत्।
अतः साक्षात् आचार्यस्य मुखेन श्रोतुं शक्यते इति अहं प्रविष्टवान्। आचार्यः बहु सम्यक् पाठं कृतवान्, तत्र शाब्दबोधस्य सम्यक् परिचयं कृतवान्। तत्रापि स्फोटस्य परिचयसमये परा पश्यन्ति मध्यमा वैखरी वैखरी इति वाचां प्रभेदान् सम्यक् सः परिचायितवान्। वस्तुतः एषः विषयः संशोधनस्य विषयः। इदानीं वदन्ति मन्त्राणां पठनं कथं परिणामं जनयति शरीरे इत्यादि विषये, तत्र एषः विषयः बहु उत्तमः आसीत्। एवमेव सम्बोधन विभक्तेः अर्थमहं वस्तुतः न ज्ञातवान् आसम्। सम्बोधनविषये उक्तवन्तः प्रकृतवाक्यजन्यबोधः यस्य भवतु इति इच्छा एव सम्बोध्यत्वं। बहु सन्तोषः अभवत् तत् श्रुत्वा। किन्तु अध्ययनसमये मयापि न्यायशास्त्रं किञ्चित् पठनीयमासीत् इति इदानीम् आचार्याणां वाक्यानि श्रुत्वा अहम् अनुभवामि। हयवदन्नपुराणिकमहोदयः मम आचार्यः उक्तवान् आसीत्, साहित्यं केवलं न पठतु, न्यायमपि पठतु इति। तत्र अनास्था प्रदर्शिता। इदानीं पश्चात्तापम् अनुभवामि। वस्तुतः न्यायशास्त्रस्य अथवा अन्यशास्त्रस्य शाब्दबोधप्रक्रियायाः ज्ञाने सत्येव साहित्यशास्त्रे एतद् वाक्यमागच्छति काव्यलक्षणे, चमत्कारजनक भावना विषयार्थ प्रतिपादक शब्दत्वम् अथवा अरविंद निरूपित सादृश्य प्रयोजक सौंदर्यवदभिन्नम् इत्यादि वाक्यानां बोधः शाब्दबोध प्रक्रियायाः ज्ञाने सत्येव भवति। अतः मम तु एवं अनुभवः। एतेन वर्गेण अहं प्रेरणां प्राप्तवान्। पुनः रसगंगाधरम् अहं पठितुम् इच्छामि। काव्यलक्षणस्य वा अलङ्कारभेदानां लक्षणानां वा ज्ञानं पुनः प्राप्तुम् इच्छामि। धन्योऽस्मि इत्युक्त्वा विरमामि। महेश काकत्कर महोदयाय धन्यतावादाः। पूर्वमुक्तं मया अत्र शताधिकाः जिज्ञासवः भागमगृह्णन् इति। अवशिष्टेषु यः कोऽपि स्वानुभवं कथयितुम् इच्छति चेत् तत्र अवकाशः प्रकल्प्यते। तत्रापि द्वाभ्याम् अवकाशः प्रकल्प्यते। इदानीं तेषाम् अवसरः। द्वारमुद्घाटितं। स्वानुभवं कथयितुम् अर्हन्ति। वक्तव्यमिति प्रार्थयामि। हरि ओम्। भवतु। प्रणमामि, नमांसि। अत्र विगतेभ्यः 10 दिवसेभ्यः शाब्दबोधवर्गः प्रचलति। तदर्थम् अहम् अस्माकं कुलपतिवर्याणां के देवनाथन् महाभागानाम् अतीव धन्यवादज्ञापनं व्याहरामि। यतोहि किम् एते 10 दिवसेषु ये मुख्याः बिन्दवः सन्ति तेषां तैः स्पर्शः कृतः। कथं चिन्तनीयम् इति कश्चन मार्गदर्शनं तेभ्यः प्रदत्तमस्ति। तेषां कृते अहम् अस्माकं कुलपतिवर्याणां कृते हार्दिकान् धन्यवादान् व्याहरामि। अपि तु एते अस्माकं कुलपतयस्तु छात्रवत्सलाः सन्ति। यदा एते वैदिकविश्वविद्यालये कुलपतयः आसन् तदानीन्तनकाले एतैः छात्रप्रीत्या कश्चन स्वकीयः ग्रन्थः व्युत्पत्तिवाद शक्तिवाद शब्दशक्तिवाद अनयोः कश्चन तुलनात्मकम् अध्ययनम् इति ग्रन्थः मह्यं समर्पितम् आसीत्। तदानीन्तनकाले अहं ज्ञातवान् अयो एते कुलपतयः सन्ति तथापि अहङ्कारस्य लेशमात्रमपि न वर्तन्ते। ततः अद्यावधिपर्यन्तम् अहं एतत् अनुभवामि। अद्यत्वेपि कुलपतिपदं तु अत्यन्त व्यस्तकरं पदं भवति। तथापि अध्यापने एतेषां रुचिः ततः अपि किञ्चित् कालं स्वीकृत्य अस्मान् बोधितवन्तः। अपि तु सम्यक् बोधितवन्तः। कुत्र कुत्र कथम् अस्माभिः चिन्तनीयम् इति मार्गदर्शनं कृतवन्तः।
अतः अहं भूरिशः धन्यवादान् व्याहरामि। अपि च अयं च कार्यक्रमः संस्कृतभारतीपक्षतः प्रचाल्यते, तन्निमित्तं संस्कृतभारती अपि धन्यवादार्हा संस्था वर्तते। सम्यक् चिन्तनं तेषाम्। अन्तिमे च दिवसे वाक्यार्थः कथं भवति इति वाक्यार्थसभायाः ये धुरीणाः सन्ति तेषामेव अध्यक्षे तेषामेव समुपस्थिते सति अयम् अत्र धात्वर्थविषयकः वाक्यार्थः अत्र समुपस्थापितः। तत्र वाक्यपदीये ग्रन्थे द्वितीयाकारके तत्रापि च प्राच्यनैयायिकपक्षमादाय अयं च वाक्यार्थः अत्र प्रवर्तितः। क्रमशः वाक्यार्थः आसीत्, सुमधुरः वाक्यार्थः आसीत्। तन्निमित्तमपि द्वौ विद्वांसौ स्तः, तयोः अपि हार्दिकं धन्यवादान् व्याहरामि। अन्ते किमपि अहं वक्तुम् इच्छामि। किमस्ति इति आन्लैन् माध्यमेन किञ्चित् परिचयमात्रं भवति। शाब्दबोधविषयकम् अत्र परिचयः अस्माभिः ज्ञातः, परञ्च मम निवेदनम् एतदस्ति यत् शाब्दबोधविषयकम् एकं ग्रन्थम् अङ्गीकृत्य, साक्षात् एकं ग्रन्थम् अङ्गीकृत्य पन्तिशः तस्य व्याख्यानं भवेत्। तत्तु अत्र शाब्दबोधः व्याकरणशास्त्रेपि मीमांसाशास्त्रेपि न्यायशास्त्रे वर्तते, अपि च षट् सम्प्रदायेषु वर्तते। प्राच्यन्याये नव्यन्याये तथैव मीमांसायामपि तथैव व्याकरणेपि प्राच्यनव्यभेदेन कमपि एकं सम्प्रदायं स्वीकृत्य एकम् एव ग्रन्थं स्वीकृत्य पन्तिशः अध्ययनं भवेत् इति अहं विनिवेदयामि। संस्कृतभारतीं विनिवेदयामि, अस्माकं कुलपतिमहोदयं विनिवेदयामि, अस्माकं वाक्यार्थसभायाः अध्यक्षाः तान् अपि विनिवेदयामि। तेषामपि शैली अतीव निपुणा वर्तते, अत्यन्त छात्रोपकारिणी शैली वर्तते अस्माकं विश्वनाथमहाभागाणाम्। अहम् एतदेवं विनिवेद्य स्ववाग्व्यापारं समुपसंहरामि। धन्यवादाः। एतावत्पर्यन्तं श्यामसुन्दरशर्मा महोदयेन स्वानुभवः अथवा स्व अनुभव कथनं तत् कृतं। धन्यतावादः तस्मै। इतः परम् एकस्य अवकाशो वर्तते। उमामहेश्वर आर्य अग्रे सरामः। TNP महोदयस्य। योऽयं वाक्यार्थवर्ग प्रशिक्षणवर्गः 10 दिनेषु अत्र सञ्चालितः। तस्य समायोजकेषु मूर्धन्यं वहन्ति तत्र भवन्तः शास्त्रधुरन्धराः TN प्रभाकरवर्याः, ये च संस्कृतभारत्याः दक्षिणकर्णाटकप्रान्तस्य अध्यक्षाः वर्तन्ते। एवमेव अस्याः विद्वत् परिषदः अपि अध्यक्षाः वर्तन्ते। ते इदानीं विद्वत् परिषदः विषये कानिचन वाक्यानि वदन्ति। तान् अहं प्रार्थयामि, बोधयन्तु अस्मान्। हरि ओम्। सर्वेभ्यः मामकाः प्रणामाः। श्रूयते किल? श्रूयते। साधु। अस्माकं देशस्य नाम अस्ति भारतम् इति। भारत इत्युक्ते भासि ज्ञानस्य कान्तौ रतः देशः भारतदेशः इति विख्यातः अस्ति। तादृश भारते वयं सर्वे समुत्पन्नाः धीमन्तः बुद्धिमन्तः। भारते जनिः इत्येव अस्माकं सौभाग्यस्य स्थानं भवति। तादृश भारते ये जाताः तेषां विषये पंचतन्त्रे एकवाक्यमस्ति। किमित्युक्ते काव्यशास्त्र विनोदेन कालो गच्छति धीमताम् इति।
अस्माकं सर्वेषामपि भगवता कालावकाशः प्रदत्तः अस्ति। तस्य कालावकाशस्य पूर्णविनियोगः साधुविनियोगः कथम् इत्युक्ते काव्यानाम् अभ्यासः भवेत्, शास्त्राणां चिन्तनं भवेत् इति निश्चितः अयं विषयः अस्ति। काव्यानाम् अभ्यासेन मनोल्लासः भवति, जीवन मौल्यानि च वयं जानीमः। एवञ्च शास्त्राणाम् अध्ययनेन चिन्तनेन च बुद्धिः तीक्ष्णा निशिता च भवति। अतः नाणकस्य एकं मुखं काव्यम् अपरं मुखं शास्त्रम् इत्युच्यते। शास्त्राणाम् अध्ययनेन यदि मनः शान्तं न भवति चेत् तेन उपयोगः न भवति। संघर्षार्थं केवलं वादविवादार्थं शास्त्राणि न प्रवृत्तानि इति अस्माभिः सम्यक् चिन्तनीयम्। एकः एवं वदति, तर्कः अप्रतिष्ठः। तर्हि तर्कः एव न करणीयः वा? यस्तर्केण अनुसन्धत्ते तं धर्मं वेद इति तर्केण अनुसन्धानं करणीयम् इत्येव नियमः अस्ति। तर्हि तर्कः कीदृशः स्यात् इत्युक्ते दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्कोऽनुसन्धीयताम्। पूर्वनिविष्टचिन्तनभूताः एव भूत्वा मया यदुच्यते तदेव सर्वदा सर्वथा सत्यम् इति मा मन्यताम्। तत्र दुस्तर्कः मास्तु, श्रुतिमतस्तर्कोऽनुसन्धीयताम्। श्रुतिविहिततर्कः यः अस्ति सः तर्कः अनुसन्धीयताम् इति। तदर्थं शास्त्रचिन्तनम् अत्यन्तम् अनिवार्यमस्ति। पूर्वं कुमारिलभट्टैः एवं प्रतिपाद्यमानमासीत्। कथमित्युक्ते पूर्वार्धे इत्युक्ते पूर्वाह्णे श्रुतीनाम् अध्ययनं, वेदाध्ययनं, वेदाभ्यासः, वेदपारायणं तादृशविषयः। अपराह्णे काव्यानां शास्त्राणां च अध्ययनम् एवमासीत् पूर्वं जीवनमिति तैः उच्यते स्म, तैः लिख्यते स्म। तदस्माभिः ज्ञातव्यम्। विश्वप्रसिद्ध शिलावैभवयुक्त देवालयः कर्णाटकस्य बेलूरु इत्यत्र अस्ति। हासनमण्डले जनपदे बेलूरु इत्यत्र अस्ति। तत्र बहूनि शासनानि सन्ति, शिलाशासनानि। तेषु प्रसिद्धम् एकं शासनम् इत्युक्ते सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते। सत्यं सत्यं पुनश्च सत्यम् उद्धृत्य भुजमुच्यते। किमित्युक्ते वेदात् शास्त्रं परं नास्ति अथवा वेदशास्त्रात् परं नास्ति, न दैवं केशवात् परम्। अतः जगती तले अत्यंत प्राचीना तथा च प्रथम साहित्यं यदस्ति तत् वेद साहित्यं। तदाधारीकृत्यैव अस्माकं सर्वाण्यपि शास्त्राणि दर्शनानि प्रवृत्तानि सन्ति। संस्कृतभारत्याः अयं कश्चित् महान् उद्देशः अस्ति, संकल्पः अस्ति। कः सः इत्युक्ते सम्भाषणात् शास्त्रपर्यन्तम् इति तत्सूत्रम्। सम्भाषणेन आरम्भः शास्त्रपर्यन्तमपि एकः स्व अध्ययनं कुर्यात् इति अयं विचारः अस्ति। तदर्थम् अस्माकं कार्यं प्रवर्तते। तदङ्गत्वेनैव विद्वत्परिषत् आरब्धा अस्ति। विद्वत्परिषदः तत्त्वावधाने संस्कृतविश्वविद्यानिलयश्च सहयोगत्वेन कर्णाटक दक्षिणप्रान्तस्य विभागतः इयं गोष्ठी प्रवृत्ता। 10 दिनेभ्यः शाब्दबोधवर्गः बहु सम्यक् अभवत्। स्वनामधन्याः देवनाथाचार्याः स्वकीय वाग्विलासेन चिंतन मूर्धत्व स्वरूपेण तैः बहु सम्यक् विचाराः प्रपञ्चिताः। यदर्थं वयं सर्वे तेषां कृते बहुधा धन्यवादान् समर्पयामः, अहञ्च व्यक्तिगतरूपेण। एवञ्च विद्वत्परिषदः एतानि कार्याणि सन्ति यत् शैक्षिक अनुभव संग्रहः विदुषां तथा च प्रसारः, शास्त्राणां संरक्षणार्थं पूर्वं ये प्रयत्नाः कृताः तेषाम् अनुसरणम् अनुसन्धानं शास्त्रिणां च, तथा च शताधिक विद्वांसः
शास्त्रविषयेषु विशिष्य युवानः प्रवृत्ताः भवेयुः, तदर्थमपि अस्माकं चिन्तनम् अस्ति। अतः संस्कृतभारत्याः ये प्रकल्पाः सन्ति, संस्कृतसम्भाषणशिबिरं, प्रगतसम्भाषणशिबिरम्, आवासीय प्रशिक्षणवर्गः, नैपुण्यवर्गः, अभ्यासवर्गः, सरला संस्कृतशिक्षणं, गीताशिक्षणं, पत्रिका प्रसारः, विविध पुस्तकानां प्रकाशनं, तैः सह अपि प्रामुख्यं भजते विद्वत् परिषत्। तदर्थं ये विद्वांसः सन्ति, विशिष्य युवानः, तथा च ये कृतभूरिपरिश्रमाः वयसा च वृद्धाः, तेषां सर्वेषामपि सहयोगः अत्र नितरां भवतु इति अहं सर्वान् सम्प्रार्थ्य विरमामि। धन्यवादाः। संक्षेप विस्तराभ्यां प्रवदन्ति मनीषिणः इत्युक्तेः उदाहरणत्वेन गृह्यन्ते अस्माभिः श्रीमन्तः टी.एन्. प्रभाकरवर्याः। तैः कतिपयैः एव वाक्यैः पथप्रदर्शनम् अकारि, तेभ्यः धन्यतावादाः समर्प्यन्ते अस्माभिः। कार्यक्रमस्य अस्य हृदयम् इदानीम् उद्घाटितं भवति। येषां शास्त्रनिधीनां नामधेयं वयं संस्कृतकुटुम्बिनः सगौरवं साभिमानं कथयितुं शक्नुमः, तादृशाः महामहोपाध्याय बिरुदभाजः, राष्ट्रपति पुरस्कार पुरस्कृताः, शास्त्ररत्नाकर इति, दर्शनालंकार इति च विद्वांसैः स्तूयमानाः शास्त्रनिधयः श्रीमन्तः तत्र भवन्तः विश्वनाथ गोपालकृष्ण शास्त्रिवर्याः इदानीं सारस्वतं भाषणं विधास्यन्ति। तानहं सप्रश्रयं सप्रणति अनुरुन्धे अस्मान् स्वीयवचोभिः वर्धयन्तु इति। अन्म्यूट् कर्तव्यम् अस्ति। श्रूयते खलु? एवं एवं श्रूयते। गुरुभ्यो नमः, महभ्यो नमः। शास्त्राब्धि पारदृश्यानं संग्रहीणं तत्त्वनिधिं भजे श्री भारतीतीर्थ गुरुं भक्तौघदायकं विद्या विनय संपन्नं वेतरागं विवेकिनं वन्दे वेदांत तत्त्वज्ञं विधुशेखर भारती। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। मान्याः सहृदयाः विद्वांसः कुलपति महोदयाः, ते तु अत्यन्तं प्रौढनैयायिकाः, नानाशास्त्रनदीष्णाः, देवनाथाचार्याः। ते एतावन्तं समयं स्वीकृत्य 10 दिनेषु पाठितवन्तः इत्येव छात्राणां भागधेयं। बहुकार्यनिमग्नाः, अनेक पठनपाठनादि कार्यक्रमेषु व्यग्राः, ग्रन्थरचना व्यासङ्गे निष्ठिताः, तथापि कुलपतिपदम् अलङ्कुर्वाणाः अपि एतावन्तं समयं स्वीकृत्य पाठितवन्तः इति महान् आनन्दः। दक्षिणकर्नाटका प्रान्तीय संस्कृतभारती विद्वत्परिषत् इमं कार्यं निर्वहति इति ते नितराम् अभिनन्दनीयाः। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति वयं सर्वेपि शृणुमः। भारतस्य प्रतिष्ठा हेतुः संस्कृतभाषा भवति। संस्कृतभाषायाः प्रचाराय प्रसाराय च बद्धादराः संस्कृतभारती सभ्याः सर्वे। तैः अनेके प्रकल्पाः देशस्य कोणे कोणे आयोज्यन्ते। तेषु अतिमुख्यतमं कार्यक्रमम् इदानीं वयं पश्यामः। शाब्दबोधवर्गः इति शास्त्रसंरक्षणे अयं तु नितरां प्राधान्यं भजते अयं कार्यक्रमः। कुतः इत्युक्ते एकं वचनं शृणुमः, इदम् अन्धं तमः कृत्स्नं भुवनत्रयं यदि शब्दाह्वयं ज्योतिरासंसारं प्रदीप्यते। शब्दस्यैव प्रामाण्यं स्वीकृत्य, शब्दप्रामाण्यं स्वीकृत्यैव वयम् अतीतम् अनागतं च विषयं ज्ञातुं प्रभवामः। वर्तमानकाले चेष्टादिनापि व्यवहारः कर्तुं शक्यः,
तथापि परोक्षतया वर्तमानेषु ज्ञानसम्पादनं वा अभिप्रायाविष्करणं वा शब्देनैव कर्तुं शक्यते। शाब्दबोधवर्गः इत्यस्य अर्थः कः इत्येतत् दशदिनेषु श्रुतवन्तः छात्राः शाब्दबोधः, अन्वयबोधः, वाक्यार्थबोधः इत्येतत् सर्वं पर्यायबोधम्। शब्दात् जायमानः बोधः शाब्दबोधः। शाब्दबोधवर्गे शाब्दबोधसम्बन्धिनः विषयाः बोध्यन्ते अथवा पाठ्यन्ते, पठ्यन्ते च श्रोतृभिः। इदमेकम् अवधारणीयं तत् वक्तुः श्रोतुश्च भेदः अस्ति। वक्तुः प्रथमं ज्ञानं भवति, तदनन्तरं तदनुकूलशब्दः तेन प्रयुज्यते। श्रोतुस्तु प्रथमं शब्दश्रवणं भवति, तदनु अर्थबोधः भवति। अतः शब्दः पूर्वतनं वा अर्थज्ञानं पूर्वतनं वा इत्यत्र विचारे वक्तृविषये अन्या व्यवस्था, श्रोतृविषये अन्या व्यवस्था। अर्थं बुद्ध्वा शब्दरचना, शब्दादर्थं जानीमः इति प्रयोगद्वयमस्ति। अर्थं बुद्ध्वा शब्दरचना इति तु वक्तृविषये, शब्दादर्थं जानीमः, शब्दादर्थविषयको बोधो जायते इत्यपि द्वितीया कोटो प्रविशति। अतः श्रोतारः शब्दस्य स्वरूपं ज्ञात्वा शब्दात् कीदृशः बोधः भवति इति ज्ञात्वा एव तादृशं शब्दं श्रुत्वा तस्य यथावदर्थं ज्ञातुं प्रभवति। अतः शब्दस्य कस्मिंश्चित् अर्थे शक्तिः अथवा लक्षणा, व्यञ्जना इत्यादिकं सर्वम् अस्ति। शाब्दबोध सम्बन्धिनः विषयाः बहवः सन्ति। इदानीं शाब्दबोधस्य तु माहात्म्यम् अस्ति। शाब्दबोधः अवश्यं सर्वैः ज्ञातव्यः भवति। विना शाब्दबोधं ग्रन्थकर्तुः अभिप्रायः अस्माभिः न ज्ञायते। अतः अभिप्रायज्ञानार्थम् अथवा स्वीय अभिप्राय आविष्करणार्थं वा शब्दमेव शरणीकुर्मः वयं सर्वे। पतञ्जलि भाष्ये एका पङ्क्तिः अस्ति, शब्दप्रमाणका वयं यत् शब्दाः तदस्माकं प्रमाणं, शब्दस्य ज्ञाने धर्ममाह न अपशब्दज्ञाने अधर्मम् इति पङ्क्तिः अस्ति। तत्र विचारः अस्ति ज्ञाने धर्मः उत प्रयोगे इति सन्देहः। यथा शब्दस्य ज्ञाने धर्मः तथा अपशब्दस्य ज्ञाने अधर्मोऽपि भवति, अथवा भूयान् अधर्मः प्राप्नोति इत्येवं शङ्काम् उत्भाव्य तत्र समाहितं भाष्यकृतिः शब्दस्य ज्ञाने धर्ममाह यत् शब्दाः तदस्माकं प्रमाणम्। वेदान्तेष्वपि श्रूयते च, श्रुतेश्च इत्यादिरीत्या बहूनि सूत्राणि सन्ति, व्यासप्रणीतानि सूत्राणि। तत्र वेदस्यैव प्रामाण्यम् अङ्गीकुर्वन्ति वेदान्तिनः। भवतु शब्दः प्रमाणमित्युक्ते शब्दस्य किं लक्षणं, शब्दाज्जायमानः बोधः भ्रमात्मको वा इत्यादिकमपि अस्माभिः चिन्तनीयमस्ति। शब्दः इत्युक्ते श्रोत्रग्राह्यो गुणशब्दः इति शब्दस्य किञ्चित् लक्षणम् उक्तं गुणसामान्यं। प्रमाणशब्दस्य तु लक्षणं तु आप्तवाक्यं शब्दः इति लक्षणं। तत्र पातञ्जलभाष्ये तु स्फोटशब्दं मनसि निधाय श्रोत्रोपलब्धिः बुद्धिनिग्राह्यः प्रयोगेन अभिचलितः आकाशदेशशब्दः इति लक्षणम् उक्तम्। तत्र सर्वात्मना सर्वेषु शब्दप्रमाणेषु न लगति, परन्तु श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः प्रयोगेन अभिज्वलितः आकाशदेशः शब्दः इति स्फोटशब्दं मनसि निधाय तादृशं लक्षणम् अभिहितं भवति। इदं सिद्धं भवति। तर्हि शब्दः कीदृशः, वैखरी वाग्रूपो वा अथवा मध्यमायामियो नादांशः स एव स्फोटात्मकः शब्दः इत्यादि स्फोटविचारोऽपि कृतः इति इदानीं वक्तॄणां वाक्यसन्दर्भात् मया ज्ञातं। दशदिनेषु ये विषयाः पाठिताः तादृशविषयाणां ज्ञानं अस्माकं नास्ति। अतः के विषयाः स्पृष्टाः, के विषयाः वक्तव्याः इति तु न चिन्त्यते मया। परन्तु सामान्यतः शाब्दबोधे सर्वत्र प्रसिद्धाकारिका मुक्तावलीस्था पदज्ञानं तत्करणं दारं तत्र पदार्थदीः शाब्दबोधफलं तत्र शक्तिः सहकारिणी इति प्रसिद्धः श्लोकः आरभ्यते। शाब्दबोधपरिचयवाक्येषु पदज्ञानं पदार्थोपस्थितिः शक्तिग्रहः वृत्तिज्ञानाधीन पदजन्य पदार्थोपस्थितिः शाब्दबोधे कारणम् इत्यादिकं सामान्यतः तत्र उच्यते। नागेशभट्टैः कार्यकारणभावमुखेन किञ्चित् कश्चन विशेषः प्रदर्शितः। तद्धर्मावच्छिन्न विषयक शाब्दबुद्धित्वावच्छिन्नं प्रति पदनिरूपित वृत्तिविशिष्टज्ञानं हेतुः वैशिष्ट्यञ्च स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्य स्वाश्रय पदविषयकत्व उभय सम्बन्धेन इति अनुगमं मन अन्तर्भाव्य कार्यकारणभावः प्रदर्शितः। तस्य कार्यकारणभावः कीदृशः एतादृशः कार्यकारणभावः किमर्थं
क्लुप्तः अथवा स्वीकृतः इति तत्र प्रयोजनान्यपि तेनैव कथितानि। नातः अगृहीतवृत्तिकस्य नापि विस्मृतवृत्तिकस्य नापि तत्पदमजानतः नापि घटपदाद् आश्रयत्वेनोपस्थित आकाशस्य नापि जनकतया उपस्थितस्य चैत्यादेश्च बोधः इति एकां पङ्क्तिं लिखितवान् नागेश। तत्र घटः इति पदं श्रुतं मया। अथवा घटशब्दस्य कुत्र अर्थे शक्तिः इत्युक्ते घटत्वावच्छिन्ने घटपदस्य शक्तिः इति वयं ब्रूमः। परन्तु घटपदश्रवणे आकाशस्यापि उपस्थितिर्भवति, घटजनकस्य कुलालस्यापि उपस्थितिर्भवति, कलशपदस्यापि उपस्थितिर्भवति। तद् कलशपदादपि शाब्दकृतो भवति वा इत्यादिकं तु चिन्तनीयमस्ति। किञ्च समर्थसूत्रे भाष्ये गुडो मधुरः इत्युक्ते न हि गुणत्वं गुडः इत्युक्ते गुणत्वं प्रकारतया गम्यते तत् मधुरत्वम्। गुडः यद्यपि मधुरः भवति तथापि गुडः इत्युक्ते गुणत्वप्रकारकगुणविशेष्यकबोधः एव भवति, न तु मधुरत्वप्रकारकः बोधः। अतः कस्य शब्दस्य कीदृशार्थे शक्तिः इति ज्ञातव्यं भवति। शक्तिज्ञानं विना सर्वैः अपि श्रुतैः शब्दैः बोधः न जायते। अतः केचन शब्दाः श्रुतमात्राः शाब्दबोधं जनयन्ति। केचन भाषान्तरीयशब्दास्तु यद्यपि श्रुताः तथापि तेभ्यः अर्थबोधो न जायते। तत्र किं प्रमाणं किं विनिगमनम् इति चेत् शक्तिज्ञानम् अपेक्षते। तादृशशक्तिग्राहकशिरोमणिः वृत्तव्यवहारः इति वर्तते। शक्तिग्रहं व्याकरण उपमान कोशाप्तवाक्याद् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतस्थितपदस्य भक्ताः इत्यादिकं चिन्तावल्यादिषु पठितमस्ति। प्रायशः तदपि विवृतमेव भवेदिति चिन्तयामि। किञ्च शब्दाः अपशब्दाः इति द्विविधाः वर्तन्ते। शब्दानां साधुशब्दानाम् अर्थविशेषे शक्तिर्वर्तते, तर्हि असाधुशब्दानामपि अर्थविशेषे शक्तिरस्ति वा न वा इत्यत्र अस्ति मतभेदः दार्शनिकानाम्। असाधुशब्देभ्यः शक्तिभ्रमात् लक्षणया वा शाब्दबोधः इति केचन वदन्ति। ते साधुष्वनुमानेन प्रत्ययोत्पत्तिहेतवः इति भर्तृहरिकारिकावपि सममेवार्थं सूचयति। नैयायिकमतम् अनुवदति। परन्तु वैयाकरणानां सिद्धान्ते असाधुशब्दानामपि अर्थबोधकत्वम् अस्ति। तत्र किं प्रमाणम् इति चेत् भाष्यस्य वार्तिकं कात्यायनवार्तिकं समानायामर्थावगतौ शब्दैश्चापशब्दैश्च शास्त्रेण धर्मनियमः यथा लौकिकवैदिकेषु इति वार्तिकम् अस्ति भाष्ये। अतः अर्थावगतिस्तु समाना शब्दैः अपशब्दैः, परन्तु साधुभिरेव भाषितव्यम् इति स्मृतिः वर्तते, नियमः वर्तते, धर्मः सम्पादनीयः। अतः तत्त्वावबोधः धर्मः इति प्रयोजनद्वयमस्ति। तत्र धर्मसम्पादनं साधुभिरेव भाषणे एव कर्तुं शक्यं भवति, अथवा असाधुशब्दप्रयोगोच्चारणे अधर्मः भवति। याज्ञेकर्मणि सः विशेषः इत्यपि महाभाष्ये किञ्चित् घट्टं प्रदर्श्य निष्कृष्टं वर्णितमासीत्। तेषुरा हेलयो हेलयो इति पराबभूवुः तस्मात् नं लेच्छित वै नापभाषित वै इत्यादिकं उक्त्वा याज्ञेकर्मणि पुनर्नापभाषन्ते इति उक्तं। यर्वाणस्तर्वाणो नाम ऋषयो बभूवुः ते यद्वानः तद्वानः इति प्रयोक्तव्ये यर्वाणः तर्वाणः इति प्रयुज्यते याज्ञेकर्मणि पुनर्नापभाषन्ते। लोकव्यवहारे तथाविधः नियमः न परिपालनीयः इति नियमो नास्ति, परन्तु नानृतं वदेत् इति निषेधोल्लङ्घनं प्रायश्चित्तं तत्र भवति याज्ञेकर्मणि अपशब्दप्रयोगे इत्यादिकं तत्र वर्णितं। परन्तु अस्माभिः तावत् सर्वथा साधुशब्दप्रयोगे एव कार्यः। साधुशब्दानामेव व्याख्यानम् अन्वाख्यानं व्याकरणे भवति। तेषामेव च अर्थबोधकत्वं कीदृशमिति शाब्दबोधवर्गे वयं चिन्तयामः। इदानीं वाक्यार्थकर्तारौ द्वावपि विद्वांसौ परिचितौ कृतश्रमौ तत्र न्याये वेदान्ते च वासुदेवन् गोपालदेशिकन् इत्येतौ विद्वद्वरौ तत्र वाक्यार्थं सम्यक् प्रस्तुतवन्तौ। तत्र धात्वर्थविषये वाक्यार्थः कृतः। धात्वर्थविषये भट्टाचार्याणां व्युत्पत्तिवादं स्वीकृत्य तैः वाक्यार्थः कृतः। तत्रैव भूषणसारे धात्वर्थस्य सङ्ग्राहककारिका अस्ति। फलव्यापारयोर्धातुः आश्रयेत तिङ्गस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषः। तत्र पूर्वार्धे फलव्यापारयोः धातुः आश्रयेत तिङ्गस्मृताः इत्यत्र धातोः पुत्रशक्तिः तिङां पुत्रशक्तिः इति व्युत्पाद्य वाक्यार्थकरणे तत्र फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति विशेष्यविशेषणभाव विवेचनपुरस्सरं वाक्यार्थः वर्ण्यते। अतः स्तरद्वयमस्ति। पदस्य अर्थः कः एवं वाक्यस्य अर्थः कः।
वाक्ये पदानि कल्पितानि वा पदसमूहो वाक्यमिति वा इत्यत्रापि मतभेदः अस्ति। पदसमूहो वाक्यमिति गौतमीयानां मतं। वाक्यान्येव स्वारसिकानि वाक्यान्येव प्रथमं प्रवृत्तानि वाक्यस्यैव वाक्यार्थे शक्तिः अखण्डं वाक्यं वाचकम् इति अखण्डवाक्यस्फोटः सिद्धान्तः। तत्र पदविभागः कल्पितः। तादृशपदविभागपूर्वकं प्रकृतिप्रत्ययविभागपुरस्सरं तत्तदर्थविभागश्च कल्पितः। एवञ्च तत्र अन्वाख्यानसौकर्यार्थम् इयं कल्पना आश्रिता इति वैयाकरणाः वदन्ति। तत्र यद्यपि वाक्यस्फोटो अतिनिष्कर्षे तिष्ठति इति मतस्थितिः इत्येवं रीत्या वाक्यस्फोटस्यैव सिद्धान्तसिद्धत्वं वदन्ति वैयाकरणाः। एवं शाब्दबोधे बहवः विषयाः सन्ति। शक्तिविषये शक्तिः कीदृशी इत्यत्र वाच्यवाचकभावः सम्बन्धान्तरेणैव शक्तिः इति वदन्ति वैयाकरणाः। ईश्वरेच्छाशक्तिरिति वदन्ति नैयायिकाः। लक्षणा वृत्त्यन्तरम् इति स्वीकुर्वन्ति केचन। अप्रसिद्धा शक्तिरेव लक्षणा इति वदन्ति वैयाकरणाः। व्यञ्जना नाम वृत्त्यन्तरं न स्वीकार्यम् अनुमानघटार्थत्वात् इति महिमभट्टादिभिः विस्तरेण निरूपितमस्ति। तन्मतम् आश्रयन्ते केचन। परन्तु व्यञ्जनावृत्तिः अवश्यं स्वीकार्या। यद्यपि शब्दादम् अर्थं प्रत्येमि इति प्रतीतिः, तर्हि वयञ्जनिकी व्यापारः गीर्वाणगुरुणाप्यशक्यवारण इति वक्तव्यम् इति तर्कग्रन्थप्रकरणेषु दृश्यते। अतः वृत्तिविभागः, लक्षणाविभागः, व्यञ्जनाविभागः एतत् सर्वं पदार्थविषये उपयुज्यते। परन्तु वाक्यार्थविषये आसक्तिः, योग्यता, आकाङ्क्षा, तात्पर्यज्ञानम् इत्यादिकमपि अपेक्ष्यते। तत्रापि योग्यताविषये मतभेदाः सन्ति। योग्यताज्ञानं कारणमिति केचन वदन्ति। अयोग्यतानिश्चयः प्रतिबन्धकः इति अपरे वदन्ति। परन्तु उपमेव नास्ति अयोग्यताज्ञानं तु जातज्ञाने अप्रामाण्यग्राहकम् इति नागेशः लिखति। अयोग्यताज्ञानदशायामपि शाब्दबोधः भवति। तेन सम्यक् प्रतिपादितमस्ति। बन्धिना सिञ्चति इति वाक्यं स्वीकुर्मः। बन्धिना सिञ्चति इति वाक्यम् अयोग्यं। तत्र वह्नौ शेखकरणत्वं बाधितम्। अतः अयोग्यस्य अस्य वाक्यस्य अर्थबोधकत्वम् अस्ति वा न वा इति चेत् योग्यताविरहः न शाब्दबोधः इति केचन वदन्ति। तत्र अयोग्यताज्ञानं शाब्दबोधप्रतिबन्धकम् इति अपरे वर्तयन्ति। परन्तु अद्रवेण बन्धिना कथं शेखं ब्रवीषि इति श्रोतृभिः उपहासः क्रियमाणः अस्ति। सः कथं सङ्गच्छते शाब्दबोधाभावे? अतः बन्धिना सिञ्चति इति वाक्यादपि कश्चन अर्थबोधो जायते। तदनन्तरमेव उपहासः श्रोतृभिः क्रियते। अतः एतदनुरोधेन तत्र बोधः न वार्यते, परन्तु बोधो नेह वार्यते, परन्तु जातज्ञाने अप्रामाण्यग्रहः भवति इति नागेशभट्टस्य मतम्। एवमेव बहवः मतभेदाः सन्ति। तत्रापि शाब्दबोधविषये खलेकबोधन्यायेन शाब्दबोधः, राजपुरप्रवेशन्यायेन शाब्दबोधः इति रीतिद्वयमपि अस्ति। वाक्यस्य अर्थः ज्ञातव्यः। कथं? प्रथमं पदस्य अर्थं बुद्ध्वा तदनन्तरं पदार्थान्तरं बुद्ध्वा अनयोः सम्मेलनेन अनयोः सम्बन्धः आकाङ्क्षाभाष्यः वा भवतु, तद्बोधकसामग्री किञ्चित् अपेक्षिता वा भवतु, तत्र वाक्यार्थं स्वीकुर्मः। एवं पदार्थबोधपुरस्सरं वाक्यार्थबोधः इति एका रीतिः। वृद्धायुवादः शिशवः कपोताः खले यथा मे यदुवत्पतन्ति तथैव सर्वे प्रकृताः पदार्थाः परस्परेणान्वयिनो भवन्ति इति एक खलेकपोतन्यायेन शाब्दबोधः इति रीत्यन्तरं वर्णितमस्ति शास्त्रेषु। अतः शास्त्रेषु परिचयः सम्पादनीयः। तत्र सरलतया विद्यमानं विषयं प्रामाणिकया पद्धत्या निरूपयितुम् अथवा बोधयितुम् अत्यन्तं समर्थतराः अस्माकम् आचार्यपादाः देवनाथाचार्याः। ते युष्माकं भाग्यवशात् पाठकत्वेन लब्धाः। इदं तु संस्कृतभारती कर्नाटकप्रान्तीय दक्षिणसंस्कृतभारतीयाः कार्यक्रमस्य महत् भाग्यं। तादृशाः विद्वांसः यदि पाठकाः सन्ति तर्हि शास्त्रप्रवेशः सुलभः भवति। सारल्येन पाठनं तु अन्यादिशः, परन्तु विषयपरिज्ञानम् अत्यन्तप्रौढविषयाणां परिज्ञानं कथं भवेत्, अनन्तरं परिज्ञातस्य अर्थस्य सरलतया बोधनं भवेत्। यदि परिज्ञाने एव शैथिल्यं भवति चेत् तर्हि बोधने सारल्यं भवति चेदपि न किञ्चित् प्रयोजनमस्ति। अतः शास्त्रीयविषयाणां समग्रं साकल्येन अध्ययनम् अथवा तत्र परिनिष्ठितत्वं सम्पाद्य तदनन्तरं सरलतया तत् तैः बोधनं क्रियते इति महान् आनन्दस्य विषयः। अस्माकमपि भाग्यम् एतत् सद्भवन्तः भवतः सर्वानपि एतत् माध्यमेनापि द्रष्टुम् अवकाशः लब्धः। संस्कृतभारत्याः
प्रकल्पाः बहवः सन्ति। देशस्य कोणे कोणे संस्कृतभारती विभागाः बहवः सन्ति। अस्माकम् आन्ध्रप्रदेशे अपि दक्षिणप्रान्त विभागः अन्यः, पूर्वविभागः अन्यः, तत्रापि बहवः प्रकल्पाः सन्ति। परन्तु शास्त्राणां रक्षणं कर्तव्यं। शास्त्राणां रक्षणविषये शाब्दबोधवर्गः अवश्यम् अस्माभिः आरचनीयः। तत्र 10 दिनात्मकः कालः व्ययीकर्तव्यः इत्येवं यः सङ्कल्पः संस्कृतभारती संस्थया विद्वत्परिषदा स्वीकृतः सः नितराम् अभिनन्दनीयः। तदर्थं कार्यकर्तॄणां सर्वेषामपि अभिनन्दनानि वितनोमि। आचार्यपादानां विषये किमपि न वक्तव्यमस्ति। अस्माकं बहुः कालात् परिचिताः सुहृद्वराः, पण्डितप्रवराः, नैयायिकमूर्धन्याः, तेषां तु गति अप्रतिहता गतिः नानाशास्त्रेषु वर्तते इति वयं सर्वे जानीमः। इदानीं अदृश्यस्य अभिगम्यस्य यादोरत्रैः वार्णवः इति कालिदाससूक्तिं अदृश्यत्वम् अभिगम्यत्वम् उभयमपि अस्ति। तत्र श्रीहर्षः साहित्ये सुकुमारवस्तुनि दृढं न्यायग्रहग्रन्थिले तर्के वा वै संविधातरि समं लीलायते भारती। अतः तेषां तु न्यायपरिष्कारविषये महत् प्रौढपाण्डित्यमस्ति। एवं सरलतया बोधनविषये अत्यन्तं सामर्थ्यमपि अस्ति। अतः अत्र भागग्राहिणः सर्वेपि अभिनन्दनीयाः। यद्यपि शास्त्रं बहु कष्टं भवति, तत्र वयं किं कुर्मः, अवबोधः एव न भवति, वयं किमर्थं तत्र कालं यापयामः वृथा इत्येवं रीत्या तत्र तैः चिन्तनं न कृतं। यथा कथञ्चित् श्रद्धया शुश्रूषया तत्र चिन्तनं कार्यं श्रवणं कार्यम् इत्युक्तम्। एवं प्रथमतः श्रुतं श्रवणं जातं, श्रवणानन्तरं भवति मननम्। इतः परं तद् अनुवर्तनीयम्। एकवारं वर्गस्य आचरणेन वा अथवा वर्गस्य सम्पादनेन 10 दिनेषु अस्माकं कृत्यं सम्पूर्णम् इति न मन्तव्यं। कृतकृत्याः वयं यद्यपि यत्र प्रयोजनम् अस्ति, परन्तु तस्य अनुवृत्तिर्भवेत्। इतः परमपि एतादृशशास्त्ररक्षणसंरक्षणोपायाः बहवः संस्कृतभारती विद्वत्परिषदा अवश्यम् अनुष्ठेयाः। तदर्थमपि यत्नः करणीयः। तत्र ग्रन्थविषये एकेन विद्वद्वरेण उक्तम्, एकं ग्रन्थं स्वीकृत्य तत्र चिन्तनं क्रियते चेत्, प्रतिपङ्क्तिव्याख्यानं क्रियते चेत् तत्र महान् लाभः भवति। अस्मिन् विषये बहवः ग्रन्थाः वर्तन्ते, परन्तु व्याकरणे भूषणसारः, लघुमञ्जूषा, वाक्यपदीयं, पदवाक्यरत्नाकम् एवं व्युत्पत्तिवादः, शक्तिवादः इत्यादि न्यायग्रन्थाः, जगदीशस्य शब्दशक्तिप्रकाशिका इति, खण्डदेवस्य भाटरहस्यं, भाटचिन्तामणि इत्यादिकं सर्वमस्ति। परन्तु तेषां समेषां ग्रन्थानां सङ्कलनरूपं भवति आचार्याणां NS रामानुजताताचार्याणां शाब्दबोधमीमांसा इति नामकः ग्रन्थः। तत्र भागचतुष्टये सर्वे शाब्दबोधोपयोगिनः सर्वेपि विषयाः आचार्यैः सङ्गृहीता इति कृत्वा तादृशं ग्रन्थम् उपादाय तत्र एकैकस्मिन् प्रकरणे सर्वेपि ग्रन्थकाराः तत्र किं अभिप्रयन्ति, तत्र कस्य वा मतं कीदृशमस्ति इति आचार्यैः सुनिपुणं वर्तते वर्णितमासीत्। तत्र तादृशं ग्रन्थम् आदाय एकैकस्मिन् वर्गे वाक्यार्थविचारात्मकः भागः एकदा, पदार्थविचारः रूपः भागः अपरदा, तोटविचारात्मकः भागः अन्यथा इत्येवं रीत्या विभागशः तादृशं ग्रन्थम् आदाय अस्माभिः चिन्तनं क्रियते चेत् महान् लाभः भवति। श्रोतॄणामपि पठितॄणामपि सः ग्रन्थः पाण्डिचेरी इन्स्टिट्यूट् तः मुद्रापितः लभ्यते। तत्र सर्वेपि विषयाः सङ्गृहीताः भवन्ति। अनेकेषां शास्त्रज्ञानां तत्र तीर्थजनानां वचनानि सङ्गृहीतानि सारल्येन विवरणमपि दृश्यते। अतः सः ग्रन्थः परिशीलनीयः इत्यपि निवेदनं क्रियते मया। एवं बहवः विषयाः वक्तव्याः, परन्तु अल्पीयान् समयः किं वक्तव्यमिति न जाने, परन्तु उपसंहारभाषणं कर्तव्यं। सत्त्वसन्देशः यद्यपि पूर्वमस्ति चेत् तर्हि तदनुसारेण किञ्चित् वक्तुं प्रभवामि, परन्तु सत्त्वसन्देशः आचार्याणां सत्त्वसन्देशः अनन्तरम् उपक्षिप्तः अस्ति। परन्तु तैः के विषयाः पाठिताः, के अवशिष्टाः, तेषां तु आवश्यकता अस्ति इत्यादिकं ज्ञात्वा उपसंहारभाषणं क्रियते चेत् तत्र कश्चन उपयोगः अभविष्यत्। परन्तु इदानीं मया किञ्चित् वक्तव्यमिति आदिष्टम्। आदेशपरिपालनं कार्यं भवति। आचार्याणां वाक्यं श्रद्धेयं भवति इति कृत्वा परमश्रद्धेयानाम् आचार्याणाम् अभिनन्दनानि वितीर्य
भागं कल्पितवद्भ्यः संस्कृतभारती विद्वत्परिषत् सभ्येभ्यः सर्वेभ्यः साधुवादान् वितीर्य अहम् एतावता विरमामि। नमो महद्भ्यः। भगवान् श्रीकृष्णः स्वमुखे समग्रस्य जगतः दर्शनं कारितवान् इति शृणुमः वयं। तद्वत् तत्र शास्त्रीमहोदयैः शाब्दबोध प्रपञ्चस्य दर्शनं कारितम् इति भावयामि। महात्मनां दर्शनं पूर्वपुण्यलभ्यं भवति, तथैव येष्यतः शुभफलस्य हेतुरपि भविष्यति इति शृणुमः वयं। तादृशानां शास्त्रीवर्याणां दर्शनमद्य सम्पन्नं। ते अस्माभिः साक्षात्कृताः, तेषां वचांसि श्रुतम् अस्माभिः। अतः वयं सर्वे धन्याः इति भावयन्तः वयं सर्वे तेभ्यः नमो वाकं प्रशास्महे। धन्यवादाः शास्त्रीवर्याः। इतः परं सत्रसन्देशं शृणुमः। परमश्रद्धेयाः सुगृहीतनामधेयाः शास्त्रपारदर्शिनः अस्माकं कर्नाटकसंस्कृतविश्वविद्यालयस्य कुलपतयः तत्र भवन्तः ये देवनाथन् महाभागाः शाब्दबोधवर्गे गुरवः आसन् इत्येतदस्माकं भागधेयम्। विद्वांसः सन्तोपिते विदुषां वशं वदाः इत्येतत् आश्चर्यं जनयति। वयं नितराम् उपकृताः युष्माभिः इति निवेदयन् सत्रसन्देशेन अस्मान् अनुगृह्णन्तु इति सप्रश्रयं प्रार्थयामि। कमप्यनवधिं वन्दे करुणावरुणालयं वृषशैलतटस्थानां स्वयं व्यक्तिम् उपागतम् अस्माकं कुलदैवतं श्री वेंकटेशं प्रणम्य आचार्यांश्च अभिवन्द्य अहं किञ्चित् वक्तुम् इच्छामि। अस्माकम् अत्यन्तं पूज्याः तत्र विशदवाक् शिखामणयः आचार्याः महामहोपाध्यायाः विश्वनाथ गोपालकृष्ण शास्त्री महाभागाः अस्माकं प्रार्थनाम् ऊरीकृत्य अत्र दृश्यमानाः आगताः इति वक्तुं न शक्यते, दृश्यन्ते। पश्यन्तु तेषां पाण्डित्यं कीदृशमस्ति। संक्षिप्ते काले शाब्दबोधे नितान्तं पंडिताः ते। मया तु इदं भवतां सविधे उच्यते। बहुकालम् अस्माभिः अनुभूतं तेषां वैभवम्। अन्यदपि अहं वदामि, भवन्तः न जानन्ति, अस्माकं बहुकालं यावत् एते एव सभाध्यक्षाः, विद्वद्गोष्ठ्याम् एते सभाध्यक्षाः भवन्ति। सभाध्यक्षत्वे हेतुद्वयं वर्तते। तेषां पुरतः अहं वदामि। एको हेतुः, ते तु अत्यन्तं तीक्ष्णमतया कुशाग्रधिषणाः ते। अयं प्रधान हेतु। द्वितीय हेतु कश्चन अस्ति। ते तु सर्वेषां प्रियाः, पक्षपातरहितः, सर्वेषां प्रियाः। अतः ते तत्र अध्यक्षः भवन्ति चेत् अस्माकं सर्वेषामपि आनन्दः भवति, एकस्य आनन्दः इति न। तथा शृङ्गेरी श्रीचरणानाम् अत्यन्तं भक्ताः, तेषां तदनुग्रहभाजः दर्शनालङ्कार इति बिरुदेन ते सभाजिताः। तत्र प्रातस्मरणीयवरेण्यैः जगद्गुरुभिः भारतीतीर्थ श्रीचरणैः महास्वामिभिः तेषां इदं वैशिष्ट्यं वर्तते। अत्यन्तं सरलाः, भाषणे व्यवहारित अत्यन्तं सरलाः। अस्माभिः यद्यपि गौरवं प्रदर्श्यते, परन्तु व्यवहारस्तु अत्यन्तं सरलतया एव भवति। गौरवं तु अस्ति एकत्र,
परन्तु व्यवहारे तु सरलता भवति, परस्परं तथैव भाषणं भवति। तत्र भारतस्य गौरवभूताः एते महान्तः विद्वांसः एते अत्र समागताः शाब्दबोधविषये मार्गदर्शनं कर्तुं तादृशाः दुर्लभाः एते एव समर्थाः। तत्र शाब्दबोधविषये अत्यन्तं प्रकाण्डपण्डिताः, पण्डितप्रकाण्डाः इति वक्तव्यम् इति मन्ये। तत्र पेरि सूर्यनारायणशास्त्री महाभागाः तेषां शिष्यवरः इति। अनन्तरं महान्तः तार्किक दिग्गजाः आचार्याः तत्र सुब्रह्मण्यशास्त्रिणः आसन्, तेषां शिष्याः एते। न के अन्येषामपि कोटेश्वरशर्माणः तेपि अत्यन्तं महान्तः विद्वांसः करुणपत्रेषु। एतेषां महतां मम सौभाग्येन कश्चन परिचयः अनुग्रहः लब्धः इति तु मम भागधेयम् इति अहं मन्ये। एवम् अन्येषामपि लब्धमस्ति। एतद् वदामि चेत् मम वयः अन्यैरपि ज्ञायते, अतः मया ते ज्ञायन्ते तेपि ज्ञायन्ते इत्युक्ते अस्ति बहु वयः जातम्। एते अत्र समागताः इति विशेषः। एतेषां कृते मम प्रणामान् निवेदयामि। अनन्तरं शाब्दबोधविषये अस्माभिः वृत्तिपरिचयः कृतः, अनन्तरं शाब्दबोधकारणानां परिचयः कृतः, तात्पर्यस्य वृत्तित्वम् अस्ति वा न वा इति विचारः कृतः, स्फोटविषये किञ्चित् उक्तं, मुख्यविशेष्यविषये उक्तं, समासशक्तिविषये उक्तम्। एते प्रसिद्धाः विषयाः। सुबर्थः के, तिङर्थः कः इति विषये उक्तम्। एवं रीत्या तत्र सामान्यपरिचयः कृतः। इदं तु सर्वथा पर्याप्तं न भवति, अहं जानामि। अग्रिमवर्गेषु वयं कर्तुं प्रभवामः। संस्कृतभारत्याः विद्वत्परिषदः अध्यक्षः टी.एन्. प्रभाकरवर्यः अस्माकं धन्यवादस्य सर्वथा विषयाः भवन्ति। तत्र आयुष्मान् श्रीमान् उमामहेश्वरः अत्यन्तं श्रद्धालुः विद्वान् अपि वर्तते। तेन अत्र बहु कार्यं कृतमस्ति। तस्य कश्चन गणः अपि वर्तते। अस्माकं मित्रवरः वर्तते सत्यनारायणमहोदयः, यं विना संस्कृतभारत्यां किमपि न चलति, तथा मुख्यः वर्तते। अखिलभारत संस्कृतभारत्याः कार्यदर्शी वर्तते सः महोदयः। एते सर्वेपि धन्यवादार्हाः। अस्मिन् दिने चमुकृष्णशास्त्री महाभागः अपि समागतः। इदमपि अस्माकं बहु आनन्दावहं वर्तते। एते तु इदानीं दृश्यन्ते। महोदय धन्यवादः। एवं तत्र संस्कृतभारत्याः विद्वत्परिषदः साहाय्येन इदं कार्यं सरलीकृतशाब्दबोधकार्यम् अस्माभिः यथाशक्ति कृतम्। अस्माकं गुरुचरणैः एकं वाक्यम् उच्यते, महाशयः, शास्त्रं कठिनम्, अस्माभिः किं कर्तव्यं, तस्य सरलीकरणं कर्तव्यं। जनसामान्यं प्रति तदानीमेव गच्छति। वयम् इतोपि कठिनतरं लिखामश्चेत् को वा आगच्छति इति ते वदन्ति। थीसिस् लिखन्ति, थीसिस् शोधप्रबन्धं जनाः लिखन्ति, ते पश्यन्ति, अरे किं मूलग्रन्थापेक्षया कठिनम् अस्ति, एवं न लेखनीयम् इति वदन्ति। सरलीकृत्य भाषणमेव कष्टमस्ति, सरलीकृत्य कथनमेव कष्टमस्ति। यतः अन्तर्निहितं तात्पर्यम् इति अस्माभिः न ज्ञायते, सरलीकृत्य वक्तुं वयं न शक्नुमः। यत्र तु अर्थज्ञानं नास्ति तत्र वर्तमानं पदमेव ब्रूमः। आचार्यास्तु मया उक्तं तु सम्यगेव अस्ति किल, तत्र वर्तमानं पदमेव वयं ब्रूमः। सरलीकृत्य कथने महान् श्रमः कर्तव्यः। अहं सम्यक् उक्तवान् इति अहं न वदामि, परन्तु मया परिश्रमः कृतः। प्रायः तत्र प्रायः 150 विद्वांसः, तत्र बहवः विद्वांसः अपि आगताः। ममापि परीक्षा आसीत् अस्मिन् वयसि, यथाशक्ति मया कृतमस्ति। तत्र दोषाः सन्ति चेत् अत्र भवन्तः न वदन्ति चेत् श्रोतारः अनन्तरं मम कृते सूचयन्तु, अहं परिष्कृत्य किमपि कर्तुं शक्नोमि। अयम् आरम्भः एव। तत्र बहुकालम् अहं न स्वीकरोमि। संस्कृतभारत्याः कृते, संस्कृतभारत्याः विद्वत्परिषदः कृते
अतः समागतानाम् अस्माकं प्रिय आचार्याणां कृते एवं ये कृष्णशास्त्री महोदयः आगताः अन्ये च विद्वांसः ये आगताः सर्वेषां कृते मम धन्यवादाः। पुनः पुनः संस्कृतस्य सेवा अस्माभिः कयाचन रीत्या कर्तुं कश्चन उद्यमः क्रियते इति कृत्वा इति निवेद्य अहं विरमामि विस्तरात्। प्रणमामि। नमस्कारः। उमाकान्तभट्टः आगतः। उमाकान्तभट्टः दृश्यन्ते। प्रणमामि। ये च गुणाः विश्वनाथ गोपालकृष्ण शास्त्रिषु वर्तन्ते इति श्रीमद्भिः तत्र भवद्भिः देवनाथन् वर्यैः वर्णिताः अभूवन्। प्रायेण ते गुणाः सर्वेपि युष्मासु अस्माकं कुलपतिवर्येषु देवनाथन् महोदयेषु समुल्लसन्ति इति वक्तुमयं शक्नुमः। बहुधा उपकृतं भवद्भिः। इतः परमपि एवमेव उपकारः कर्तव्यः इति पुनः पुनः निवेदयन् धन्यतावादं समर्पयामि। इदानीं वयं कार्यक्रमस्य अन्तिमे घट्टे स्मः। धन्यवादसमर्पणं तदर्थम् आह्वयामि मन्मित्रं यश्च कर्नाटक दक्षिण प्रान्तस्य प्रान्त साहित्य प्रमुखः अस्याः विद्वत् परिषदः संयोजकः उमामहेश्वरः। सः इदानीं धन्यतावादं समर्पयति। प्रणामाः। व्युत्पन्नानां ज्ञानं व्युत्पन्नानां विकासाय भूयो भूयिषदा अयं वर्गः समायोजितः। तत्र व्यवहारे अन्तर्भूतानाम् अन्तर्भवतां वाक्यानां बोधः कीदृशः भवति इति ज्ञानाय अयं शाब्दबोधवर्गः नितराम् उपकारकः अस्ति। तत्र तस्य वर्गस्य समारोपकार्यक्रमः इदानीं प्रवर्तमानोऽस्ति। अस्य वर्गस्य अस्मिन् समारोपकार्यक्रमे नितरां ज्येष्ठाः करतलामलकीकृतनैकदर्शनाः महामहोपाध्यायाः अन्तर्वाणयः शृङ्गेरी महागणपति वाक्यार्थसभायाः ज्येष्ठाः आचार्याः विश्वनाथ गोपालशास्त्री महाभागाः अत्र सारस्वतोपस्थित्या उपस्थाय अस्मान् सर्वान् अपि बोधितवन्तः। तेभ्यः वयं सश्रद्धं धन्यवादान् अत्र समर्पयामः। शाब्दबोधवर्गस्य 10 दिनानि यावत् अस्मान् सर्वान् अपि नानास्तरीय अधिकारिणः बोधयित्वा सर्वेभ्यः अपि ज्ञानविकासं कृतवद्भ्यः पण्डितप्रकाण्डेभ्यः आचार्येभ्यः देवनाथन् महाभागेभ्यः वयं धन्यवादान् समर्पयामः। विशेषतः सरलया शैल्या अत्यन्तम् अल्पेन वेगेन नाना अधिकारिणः मनसा निधाय एवं परिष्कारपद्धतिं सम्प्रति अनाश्रित्य अस्माकं विकासाय तैः अत्र पाठः कृतः अस्ति। इतोपि अत्र इदं लक्ष्यीकर्तुम् इच्छामि। व्युत्पद्यमानानां नाम विकासपथे विद्यमानानां नूतनानाम् अथवा शास्त्रान्तरे अधिजिगीषूणां विकासाय ईदृशाः उपक्रमाः नितराम् उपकारकाः भवन्ति। अतः आचार्येभ्यः तत्तादृशेभ्यश्च वयं धन्यवादान् समर्पयामः। एवम् अत्र युवपण्डितयोः वाक्यार्थः धात्वर्थविषयकः नितरां बोधगम्यः आसीत्, बोधप्रदः आसीत्। तत्र PR वासुदेवन नम्बूदिरी वर्यः एवञ्च कायि गोपालदेशिकन् वर्यश्च एता उभावपि अस्माभिः प्रणम्येते। एवं TN प्रभाकर वर्याः संस्कृतभारत्याः दक्षिणप्रान्तस्य अध्यक्षाः विद्वत्परिषदः च ते अध्यक्षाः सन्ति। तेभ्योऽपि वयं धन्यवादान् समर्पयामः। इतोपि अत्र मुख्यः एषः अंशः अस्ति। प्रतिदिनम् आचार्यैः ये पाठाः कृताः सर्वस्यापि पाठस्य प्रत्यहं तत्तद्दिने एव टिप्पणी अपि सज्जीकृता अस्ति। अस्माकं YouTube चैनल मध्ये ये पाठाः प्रदर्श्यन्ते आरोपिताः सन्ति पाठाः, तत्र डिस्क्रिप्शन मध्ये पूर्णतः टिप्पणी अपि समुपलभ्यते। अतः पठितॄणां द्रष्टॄणां श्रोतॄणां च नितराम् अयम् उपक्रमः उपकारकः। तत्र सहकृतवद्भ्यः सर्वेभ्यः अपि
तत्र शास्त्राध्येतृछात्रेभ्यः वयं धन्यतां समर्पयामः। एवं विशेषतः एतादृशवर्गाणां सञ्चालनावसरे तान्त्रिकसाहाय्यं नितराम् अपेक्ष्यते। राजीववर्यः तत्र अनुजमहोदयः, हंसा भगिनी, पुष्पा भगिनी बहवः अत्र साहाय्यम् आचरितवन्तः। सर्वेभ्योऽपि वयम् अत्र ससन्तोषं धन्यवादान् समर्पयामः। एवं अत्र सादरम् अङ्गीकृत्य सभायाः निर्वहणम् एवं सभायां स्वागतं च विहितवद्भ्यां तत्र अमृतेशाचार्यवर्याय एवञ्च नवीनभट्टवर्याय च वयं धन्यवादान् समर्पयामः। नानादेशतः स्थानेभ्यश्च नानाशास्त्र अध्येतारः अत्र समुपस्थिताः, सर्वेभ्योऽपि वयं धन्यवादान् समर्पयामः। एवं अत्र ईदृशाः वर्गाः अध्येतॄणां बोधप्रदाः भवन्ति। अत्र सहकारकाः प्रत्यक्षतः परोक्षतश्च ये सन्ति तेभ्यः सर्वेभ्योऽपि धन्यवादाः। संस्कृतभारती दक्षिणकर्णाटकम् इत्यत्र यूट्यूब् वाहिन्यां सर्वेपि इमे पाठाः अस्माभिः प्राप्यन्ते। इतोपि एकः विचारः, चाट् बाक्स् मध्ये गूगल् ड्रैव् मध्ये यत् स्थापितं टिप्पणीसञ्चयः स्थापितः अस्ति, सः सञ्चयः सर्वैः अपि प्राप्यते। लिङ्क् इत्यस्य सहायेन सर्वेपि वयं प्राप्तुं शक्नुमः। अतः टिप्पणीरूपेणापि वयं प्राप्तुम् अर्हामः। अतः तत् कार्यमपि साधितमस्ति कार्यकर्तृभिः। सर्वेभ्योऽपि धन्यवादाः। अग्रेपि ईदृशाः कार्यक्रमाः भविष्यन्ति। नमस्काराः। इदानीं शान्तिमन्त्रेण सभायाः समाप्तिः भवति। सर्वे भवन्तु सुखिनः इति कथनम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।